सीतापदे राम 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 राम। श्री राम संकीर्तन की जय, श्रीमद् भागवत भगवान की जय। हरे कृष्ण हरे राम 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 हरे राम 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 राम। ஸ்ரீமத் பாகவதத்திலிருந்து 10வது ஸ்கந்தம். 10வது ஸ்கந்தத்தில் 40வது அத்தியாயம் பூர்த்தி பண்ணியிருக்கோம் அக்ரூரருடைய ஸ்துதியோட. இப்போ 41வது அத்தியாயம் பாராயணம் பண்ணோம். ஸ்ரீமத் பாகவதே தசமஸ்கந்தே அதே ஏக சத்வாரிம்சத்யாயः ஸ்ரீசுகோவாச்ச स्तवदस्तस्य भगवान् दर्शयित्वा श्रीशुको उवाच स्तवदस्तस्य भगवान् दर्शयित्वा चले बभुः भूय समाहरत् कृष्ण नडो नाट्यं विभात्मनः स्वभिः चान्तहृदं वीक्षः जलादुन्मज्य सत्परः कृत्वा चावस्यकं सर्वं विस्मितो रथमागमत् तम् अपृच्छत् ऋषिकेशः किन्ते दृष्टमिहात्पदं भूमौ वियदितो ये बहवः तथा त्वं च लक्षयामहे। अक्रूरवाच आत्पदानि यावन्ति व्योमो व्यदि वाचले त्वयि विश्वात्मके दानि किं मे अतृष्टं विपश्यतः यत्र अत्पदानि सर्वाणि व्योमो व्यदि वाचले तं त्वान् पश्यतः ब्रह्मण किं मे दृष्टं यहात्पदं यत् त्वचोतयामासस्त्यान्तनं गान्तिनी सुतः मधुराम् आनयत् रामं कृष्णं चैव दिनात्यये मार्गे रामचनः ग्राजस्तत्र तत्रोपसङ्गताः वसुदेवसुतो वीक्षः प्रीतः दृष्टिं न चाददुः तावत् रुजौगसस्तत्र नन्दगोपादयो अग्रजः पुरोभवनमासाद्य प्रतीक्षन्तो आवदस्तिरे तान् समेत्याह भगवान् अक्रूरं जगदीश्वरः गृहीत्वा पाणिं प्रश्रितं प्रहसन्निव भवान् प्रविशतामग्रे सहयानपुरीं गृहं वयत्विहावम् उच्चाद ततो द्रक्ष्यामहे पुरीम्। अक्रूरवाच नाहं भवत्यां रहितः प्रवेक्ष्य मधुरं प्रभो त्यक्तं नार्हसि मां भक्तुं दे भक्तवत्सल आगच्छयाम गेहन्नः सनादान् गुरुवदक्षज सः खज सहोबालिः सुहृतिश्च सुहृत्तम पुनिः पातरज सह गृहान्नो प्रथमेदिनां यच्चौचेन अनुतृप्यन्ति पितरः साक्नयस्वराः अपने जाङ्ग्रि युगलम् आशिश्लोक्यो बलिर्महान् ऐश्वर्यमदलं लेभः गतिम चैकान्तिनां दूयाम् आवस्त्याङ्ग्रि अवनेचन् यस्त्रीलोकान् चुषयो आवुनन् सरसादत्तया सर्वः स्वर्जातः सहरात्मजाः। देवदेव जगन्नाथ पुण्यश्रवण कीर्तन हेतुत्तम श्लोक नारायण नमोस्तुते नारायण नमोस्तुते। श्री भगवाच आयस्ये गेहमहम् आद्य समन्वितः यद् चक्रतुहं हत्वा विदृश्य सुहृत्प्रियम्। श्रीशुको उवाच एवमुक्तो भगवता स्वाक्रूरो विमणायव पुरीं प्रविष्टस्कंसायः कर्मावेत्य गृहं ययो अदा अपराह्ने भगवान् कृष्णः सङ्कर्षणात् पितः मधुरां प्राविशत् गोपैः तितृक्षुः परिवारितः तदर्शदां स्फाटिक तुङ्गगोपुर द्वारं बृहत् हेम कपाटधोरणं ताम्रार गोष्ठां परिगाधुरासदाम् उद्यान रम्योपवनोपशोभितां सौवर्ण शृङ्गाडक हर्म्यनिष्कुडैः श्रेणी सभाभिर्भवणिरुपस्कृतान् वैदुरभद्रामलनीलविद्रुमैः मुक्ता हरिद्भिः बलभीषु वेदिषु ज्येष्ठषु जलं मुखरन्ध्रकुट्टिमेषु आविष्टपारावत् बर्हिणादिदां संसिक्तरत्यापणम् अर्घचत्परां प्रहीर्णमाल्याङ्गुरलाच तण्डुलाम् आवर्णकम्बैः तदिचन्दनोक्षितिः प्रसूर्णदीपावलिभिः सबल्लभिः सवृन्दरम्भाक्रमुभिः सकेतुभिः स्वलङ्कृतद्वारगृहां सबट्टिगैः तान् सम्प्रविष्टः वसुदेवानन्तनो वृतः वयस्य नरदेववत्मनः दष्टं समयस्त्वरितः पुरस्त्रियो हर्म्याणि चैवारुरुहुर्नृवोत्सुकाः काश्चित् विवर्यकृतवस्त्रभूषण यस्मत्य शैकं युगलेशपदापरहं यदैकवस्त्रश्रवणैकनूपुराः नाङ्क्त्वा त्रिदीयं त्वपराश्च लोचनं
अष्टन्ते यगस्तद्वास्य सोत्सव अभ्यज्यमानः अकृतोपमज्जनाः स्वपन्त्य उत्थाय निस्पनं प्रभावयन्त्यो अर्बम् अबोह्यं मातरः मणांसि दासम् अरविन्दलोचनः प्रकल्पलीला हसिता अवलोकनिः जहरमत्त तिरदेन्द्र विक्रमः दृशां ततच्छीरमणात्मनोत्सवं दृष्ट्वा मुहुषुधमनुत्वचेतसस्तं तत्प्रेक्षणस्फीतसुदोक्षणं लप्तमाणाः आनन्तमूर्तिम् उपगुह्य दश आत्मलप्तम शिष्यत्वचो जहुर् अनन्तम् अरिन्तमादिं रासादशिखरारूढः प्रीत्युत्पुल्लमुखाम्बुजः अप्यवश्यन सौवर्णस्यैः प्रमदः बलकेशवौ तत्यक्षधे सोदपात्रैः षड्गन्धैरप्युपायनैः तावणक्षः प्रमुदितस्तत्र तत्र पुजादयः ओषुपौरः अहोर्गोप्यस्तवः किमाचरन् महत् यो ह्येदौ अनुपश्यन्ति नरलोक महोत्सव रजकं कञ्चित् आयान्तम् रङ्गाकारं कदा कृजः दृष्ट्वा याचते वा संशय दौदान्युत्तमानि च देह्यावयो समुचितान्यङ्गः वा संशये चार्हदोः भविष्यति परं शय्यतादस्ति न संशयः न याचितः भगवतः परिपूर्णेन सर्वतः साक्षेपं वृषितः प्राहभृत्यो राज्ञः सुदुर्मतः एतुसंजय वा संशय नित्यं गिरिवने चरः परिदत्त किमुत्वृत्ता राजद्रव्याण्यभीप्सतः यादोषपालसमैवं प्रात्यं यदि जिजीविषां वर्तन्ति क्रन्ति लुम्पन्ति तृप्तं राजकुलानि वै वर्तन्ति क्रन्ति लुम्पन्ति तृप्तं राजकुलानि वै एवं विगतमानस्यः कुविदो देवकी सुतः अजगस्य कराग्रेण शरः कायात् अपादयत् तास्यानि निर्जीविनः सर्वे वासः कोशान् विसृज्यभिः तत्र बहु सर्वतो मार्गं वासं च चक्रुः अच्युतः वसत्वा आत्मप्रिये वस्त्रे कृष्णः सङ्घर्षणस्तदा शेषान् यादत् गोप्यो विसृज्य भुवि कानिचित् तदस्तवायुः त्रिदस्य दयोर्वेषमकल्पयत् विचित्रवर्णैश्चैलैः अकल्पैर् अनुरूपतः नाललक्षणवेषाप्यम कृष्णरामो विरेचतुः स्थलं कृतौ बालगजव पर्वणि वसिदेरतौ तस्य प्रसन्न भगवान् प्रादत्त सारूप्यमात्मनः स्वयं च परमं लोके वैपरीस्पर्यं मृदिन्द्रियम् अधसुदां भवनं मालाकारस्य चक्पतुः तौ दृष्ट्वा स समुत्थाय ननाम सरसाभिः तयोरासनमाणीयः पथ्यम च अर्घ्यार्हणादिभिः पूजां चाणो गयोश्चक्रे स्रग्ताम्बूल अनुलेपणिः प्राहणसंस्थात्तकं जन्मः पावितं च कुलं प्रभो पितृदेवाश्रयो मह्यं ज्येष्ठः श्यागमनेन वां भवन्तः किल विश्वस्यः जगतः कारणं परम अवतीर्ण विहांसेन क्षेमाय च भवाय च न हि वां विषमादृष्टिः सुहृदोर्जगदात्मनो समयोः सर्पपोदेश भजन्त भजतोरपि तावाज्ञापयतं प्रत्यम किमहं करवाणि वां पुंस अत्यानुग्रहो शेषः भवद्भिर्यन्नियुज्यते इत्यभिप्रेत्य राजन्त्र सुदामः प्रीतमानसः सस्तैः सुगन्धैः कुसुमैर्माला विरचिता तदौ दाभिः स्वलङ्कृतौ प्रीतौ कृष्णरामौ सहानुगौ प्रणदाह्यं प्रसवर्णायः तदुर्वरदो मरान् स्वभिः वप्रचलं भक्तिस्तस्मिन् एव अखिलात्मनि तद्भक्तिश्च सौहार्तं वोदेषु च तयां परम एतस्मै वरं तत्त्वः श्रियं चान्वयवर्तिनीं बलमायुजसः कान्तिमं निर्जहाम सहस्रजः इति श्रीमद्बाहुल्य महापुराणे परमहंस संहितायां दशमस्कन्धे पुरप्रवेशो नाम एकचत्वारिंशत्यायः श्री नमः शर्मः गोपिकार्जुनस्मरण अदत्ते चत्वारिंशत्यायः श्रीसुवाच अदव्रजन राजपदेन माधवः स्त्रियं गृहीताङ्क विलयपवाचनां विलोक्य गुप्तां कवतिं वराननाम पप्रच्छयान्तिं गृहप्रहसन रसप्रदः कात्वं वरो वेददो हाणुलेपनं कास्याङ्गने वा कथयस्पसादनः देख्याव्योर् अङ्गविलेपम् उत्तमं श्रेयस्ततस्तः नचिरत् भविष्यति शैलेन्द्री उवाच दास्यस्म्यहं सुन्दरकंसम्मदा त्रिविक्रणामः क्षणुविलेपं कर्मणि मद्भावितं वोच पदेरधिप्रियं विना युवां को अन्यतमस्तदर्हति रूपवेशलमाधुर्यं हसितालाभवीक्षितः लक्षदात्मः ततोः सान्त्रं उभयोरनुलेपनं ततस्ताव अङ्गराकेन स्ववर्णेधर शोभिना सम्प्राप्त परभागेन सुसुभाते अनुरञ्चितो प्रसन्न भगवान् कुब्जाम त्रिविक्रम रुचिरानाम ऋज्वीम कर्तुं मनश्चक्रे दर्शकेन दर्शने फलं पद्यमाक्रम्य प्रबले तयङ्गुल्योत्थानं पाणिना प्रहृत्य चुबिके
अध्यात्मोदनीनम् अदच्युतः स तदच्च समानाङ्गी बृहत्श्रोणी वयोधरां महन्तस्पर्शनात् सत्यः बभूवः प्रमोदोत्तमा अदोर्व गुणोदादिः सम्पन्न प्राह केशवम् उत्तरीयान्तम् आकृष्य स्वयन्ते चातहर्चयः ये हि वीरगृहं यामहो न त्वां त्यक्तिमहोत्सहे त्वयन्मदित चित्तायः प्रसिद्धः पुरुषशभः एवं स्त्रियः याच्यमाणः कृष्णरामस्य पश्यतः मुखं वीक्षाणुकाणां च प्रहसंस्थम् उवाचः ये श्यामि ते गृहं सुप्रो पुंसाम् आदिविकर्षणम् साधितात्वः गृहाणां न पान्तानं त्वं परायणम् वान्यदां प्रचनमार्गे फणिक्पतिः नानोपायन ताम्बूलं षड्गन्धः सकृजाच्युतः तत्तर्शन स्मरो क्षोभात् आत्मानं नाविदन् स्त्रियः यशस्तवास कबर्ह वलयाल्लेख्यमूर्तयः तदपौराणं पृच्छमाणो तरुषः स्थानमच्युतः तस्मिन् प्रविष्टः ददृशे धनुरयन्त्रं इवात्पदम् पुरुषै बहुभिर्गुप्तम् अच्युतं परमत्तिमत्ते वार्यमाणो रविः कृष्णप्रसख्यः धनुरादते हरेण वामेन शरणमुत्तरं सज्जं च कृत्वा निमिषेण पश्यतां नृणां विकृष्य प्रपञ्च मध्यदोः यदेक्षदण्डं मदगर्योरुक्रमः तरुषो भज्यमाणस्य सप्तः कमरोदस्य दिशः पूरयामास यं श्रुत्वा कंसस्त्रासम् उपागमत् तत्रक्षणः सानुचरः कुपितः आदतायिनः गृहीतकामः गृह्यतां पद्यतामिति अदन दुराभिप्रायान् विलोक्यः बलकेशव तन्मणः आदायः सकलः तंश्च जग्नदहो बलं च कंसप्रहितं हत्वः सालम् मुखात् ततः यष्कम्य चेरदुःखष्टः निरीक्षः परसम्पतः तयस्ततत्पुदं वीर्यमं दशाम्यः परवासिनः तेज प्राकल्प्यं रूपं च मेणिरे विबुधोत्तमं तयर्विचलदो सुपैरम् आदित्यो हस्तम् उभेयवान् कृष्णराम हृदौ गोभिः पुरा चकडमि यदुः गोप्यः मुकुन्दविगमः विरहातुरा या आशा सदा शिष हृदा मधुपुर्य भुवन् संवसदां पुरुषभूषणगात्रलक्ष्मीं हित्वेतरन्नु भजदश्चकमे अयनं श्रीः अवनिताङ्ग्रियुगलौ वक्पः शिरोपसेचनम् ओषधस्तम सुगम रात्रिं ज्ञात्वा कंसचिकीर्षितं कंसस्तदंशो भङ्गं लक्षणं स्पलस्केचः कपदं निशम्य गोविन्द राम विक्रीडितं परम ते प्रजागुरुः वेदः दुर्निमित्तानि दुर्मदिः बहुन्यचष्टोभयदा मृत्युदौद्यकराणि च आदर्शनं ससरसः प्रतिरूपे च सत्यभिः असत्यभिः तृतीय च तैरूप्यं ज्योतिषां तथा चित्रप्रतीतिच्छायायां प्राणघोषाणुपश्रुतिः स्वर्णप्रतीतिर्वक्षसुः स्वपादानाम् आदर्शनं स्वप्ने प्रेत परिष्वक्तः कल्याणं विषादनं यायन्नलधमाल्यैकैस्तैलाप्यक्तो दिगम्बरः अन्यानिः चेतनबोधनः स्वप्नजागरितानि च पश्यन् मरणसन्त्रस्तः निद्रां लेवे न चिन्तयां ज्येष्ठायं ऋषिकौरविः सूर्यः चाप्य समुद्यते कारयामास वै कंसः मल्लक्रीडामहोत्सवम् आणचः पुरुषारङ्गमध्वजवेद्यश्च जग्निरे मंचालघृतः शक्तिः पदागचैलधोरणिः देशपौरः जानपदः ब्रह्मक्षत्रपुरोगमः यदोपजोषमविभुषः राजानश्च कृतासनः कंसः परिवृतः वाद्यः राजमञ्च उपाविशत् मण्डलेश्वर मध्यस्थः हृदयेन विधूयता वाद्यमानेषु बुधुर्येषु मल्लधालोत्तरेषु च मल्लः स्वलङ्कृता तप्तः सौवाद्यायः समाविशन् चाणुरमुष्टिककूडः सरस्तोषल एव च स आदितिर् उपस्थानं वल्गवाद्यप्रहर्षितः नन्दुः वादिको गोपः भोजराज समापदः निवेदितो उवायन्नास्ते एकस्मिन् पञ्च आविशन् श्रीहरे नमः शर्म गोपिकाचमनस्मन् गोविन्द गोविन्द अदत्री सत्वारिं सत्यः श्रीशुवाच अथ कृष्णस्य रामस्य कृतसौ च परन्तपः मल्लतुन्दुभि निर्घोषं श्रुत्वा द्रष्टुमुभे यदुः रङ्गद्वारं समासाद्य तस्मिन् नागम् अवस्थितम् आभस्यन् कुवलयापीडं कृष्ण अम्बष्ट प्रचोदितं मत्वा परिकरं सौरिः सम्मुख्यः
कुडिलालघान् उवाच हस्तिमं वाचः मेघनाद गभीरया अम्बष्ट मार्गं नौ देख्य वक्रममाचरम् नो चैत सुगञ्चरम् त्वाद्यः नयामि हि यमसाधनम्। एवं निर्बत्सितो अम्बष्टः कुपितः कोपितं च गजम् चोदयामास कृष्णः कालान्तक यमोपमम् हरीन्द्रस्तम् अभितृत्य हरिणः तरसा गृहीते करते विगलितः स्वामम् निहत्य अङ्घ्रीषु बलीयत सकृतस्य तम चक्षाणु प्राणदृष्टिस्य केशवम् परामृशत्तपुष्करेण स प्रसख्य विनिर्गतः पुच्छः प्रकृत्यादिबलं दर्शः पञ्चविंशति मे वचगर्ष यदा नागं सुवर्ण एव लीलयः स पर्यवर्तमानः सव्यदक्षिणदो अच्युतः प्रमः प्राम्यमानः गोवत्सनेव बालकः तथा अभिमुखमप्यत्यः प्राणिना आहत्य वारणं प्रात्रवर्णपातयामास स्पृश्यमाण पदे पदे सदा वर्णक्रीडयः पोपौ पदित्वा सहसोत्थितः तमत्वा पदितुं कृतः दान्ताप्यं स आहणतक्षितिं सविक्रमे पदि हदे कुञ्जरेन्द्रो अद्यमर्षितः चोद्यमाणो महामतः कृष्णमप्यत्र बद्धरुषा तमापदन्तमासात्य भगवन् मधुसूदनः निकृह्य पर्णः अन्तं पातयामास बोतले पादि तस्य पदा आक्रम्य मृगेन्द्रे बलियः तन्नमुत्पट्यं देनेपं हस्तिपञ्चाहणधरिः मृदगमन्त्यवमुत्सृज्यः तन्दपाणिः समावेशत् असंयस्तं विषणः शृङ्ग मदबिन्दुभिरङ्गितः विरडस्वेदकाणिः वदनाम्बुरुहो बभव हृदौकोपहि कतिपय बलदेव जनार्दनव रङ्गं विभिसतु राजन् गजतन्दवरायुधव मल्लानाम् असनिर्नृणां नरवरः स्त्रीणां स्मरो मूर्तिमान् ओमर्ण स्वजन असतां क्षितिभुजां शास्ता सवित्रोः शिशुः मृत्युर्भोजपदे वराड विदुषां तत्त्वं परमयोगिनां वृष्णीनां परदेवतेति विदितो रङ्गगदः साक्रजः रङ्गं गदः साक्रजः हदं कवलयापीडं दृष्ट्वा तापि दुर्जयो हंस मनस्यपि ततः प्रसम उद्विजिते उद्विजे ध्रुव दौरजितरङ्गगदः महापुजः विचित्रवेषाभरण शगम्बरौ यदा तावुत्तमवेषधारिणः मणक्षिपन्तौ प्रभया निरीक्ष्य तावुत्तमपूरुषौ जनः मञ्चस्थिता नाहरराष्ट्रकः ध्रुव महर्षवेगोत्कलिदेक्षणाननाः पपुर्नतप्तः नयनेस्तदाननम् पिबन्तैव सक्षत्वं लिखन्तैव चिक्वया जिक्रन्तैव नासाप्यं श्लिष्यन्तैव बाहुभिः ओज परस्परं देवैः यथा दृष्टं यथा श्रुतं तत्रो बहुनमाधुर्य प्राकल्प्य स्मारित इव एदो भगवतः साक्षात् हरे नारायणस्य हि अवतीर्ण अभिहांसेन वसुदेवस्यं वेश्मनि येष वैकलदेवक्यं जातः नीतश्च गोकुलं कालमेतं वसन्नगौडः ववृद्धे दन्तवेश्मनि बोधनानेन नीदन्तं चक्रवादश्च दानवः अर्जुनः कुख्यः केशे धेनुः अन्ये च दत्विताः भावसपालयेतिनः तावक्ष्णेः परिमोचिताः कालियो तमिदसर्वः इन्द्रश्च विमदक्ततः शब्दाहम् एकहस्तेनः कृतः अत्रिप्रवर अमुना वर्तवादाशनिभ्यश्च परित्रादं च गोकुलमगोप्यास्य नित्यमुदितः हसिते प्रेक्षणं मुखं पश्यन्त्यः विविधां स्थापांस्तरन्ति स्माश्रमं मुदा वदन्त्यनेन वंशयमदः सुबहुभिः श्रुतः श्रियं यशो महत्त्वं च लप्स्यते परिरक्षतः अयं चास्याकृजः श्रीमान् रामः कमललोचनः प्रलम्बः लेखलो ज्ञानः वत्सको ये वहादयः जनेष्वेवं प्रवाणेषु दुर्यशो नणदत्सु च कृष्ण राम समापश्य चाणुर्ह वाक्यमब्रवीत् हे नन्तसून हे राम भवन्तः वीरसम्मदः नित्युत कुशलवशत्वः राज्ञ आहुदौ तदुक्षणः प्रियं रक्षणः प्रकुर्वन्त्यः श्रेयविन्तन्ते वै प्रजः मनसा कर्मणः वाचः विपरीतमनोमदो विपरीतमदान्यतां नित्यं प्रमदः गोपः वत्सबाला यदा स्फुटम् अनेशमल्लयुद्धः क्रीडन्तश्च हरयन्तिकाः तस्मराज्ञ प्रियं जोयं वयं च करवामहे ओदनेन प्रसीदन्ति सर्वभूतमयोऽन्तवः तन्यसंज्ञा प्रवेत्य कृष्णो देशकालोचितं वचः नित्यमात्मनाभीष्टं मन्यमाणो अभिनन्त्य च प्रजा भोजपदेरस्यं वयं च विपणेचरः करवाम प्रियं नित्यः तन्नः परमनुग्रहः बालं वयं तुल्यबलैः श्रीडिष्यामो यदोचितं भवेन्नियोत्तमं मातर्मः स्पृशन्मल्ल सभासदः चाणुरभवच न बालो न किशोरस्त्वं बलश्च परिणमरः लीलयेव हदोयनः सहस्रत्रिव सत्त्वप्रत् तस्मद्भवत्यं बलिभिर्योत्तव्यं न अणुयो अत्र वै मयि विक्रमवाष्णेयः बलेन सह युष्मुष्टिकः
श्री हरे नमः शरण नमः गोपिका जीवन स्मरण गोविंद गोविंद अदच्छदच्छत्वारिं सत्यः शेषकोवच एवं सच्चिद संकल्प भगवान् मधुसूदनः अससादात् चाणरमष्टिकं रोहिणी सदः हस्ताप्यं हस्तयोर्बत्वा पत्यं एवच्च पातयोः विषगश्रतुरन्योन्यं प्रसक्य विजिगीषयां हरत्तित्ते हरत्नित्यं जानुत्यं चैव जानुनिः शिरः शेष्णोरसोरस्तावन्योन्यम् अभिजक्नतुः परिप्रमाण विक्षेपं परिरम्भावपादनैः उत्सर्बणावसर्बणैश्चान्योन्यं प्रत्युरुन्तताम् उत्तापनैर्उन्नयनैश्चालनैः स्थापनैरपि परस्परं जिगीषन्तौ अवचक्रतुरात्मनः अवचक्रतुरात्मनः तद्बालबलम् अत्युत्तम समेतः सर्वयोषितः ओच परस्परं राजस्म साणुकम्बा वरुतशः महानयं पदाधर्म येषां राजसभासदां ये बलपत्युत्तम राज्ञः अन्विच्छन्ति पश्यतः वज्रसारसर्वाङ्गः मल्लो शैलन्त्रसन्निभौ क्वचादि सुगमारङ्गः किशोरव नाप्तयमुणव सुगमारो किशोरव नाप्तयमुणं धर्म प्रतिक्रम कस्य समाजस्य ध्रुवं भवेत् यत्रदमः समुत्तिष्ठेन्न स्थेयं तत्र कर्किचित् न सभां प्रविशेत् प्राज्ञः सप्यदोषान् अनुस्मरन् अप्रवर्ण विप्रवर्ण अज्ञो नरकिल्बिषम् अश्नुदे बल्कदा सत्रमाविदः कृष्णस्य वदनाम्बुजं वीक्षितं समवार्युक्तं पद्मकोशमिवाम्पुभिः किं न पश्यति रामस्य मुखमादाम्रलोचनं मष्टिकं प्रति सामर्शं हंस संरम्भ शोभितं हास मष्टिकं प्रति सामर्शं हास संरम्भ शोभितं पुण्यवद प्रजपवो यदिकं त्रिलिङ्गं गूढः पुराणपुरुषो वर्णचित्रमाल्यः आपालयन् सकपलः कोणयंश्च वेणुं विक्रडयाञ्चति गिरित्रमार्चिताङ्घ्रिः गोप्यस्तव किमाचरन् यदमुष्य रूपं लावण्य सारम् असमत्वम् अनन्यचित्तं द्रक्पहि पिबन्त्य अणुसभा अभिनवं दुरापं एकन्तदाम यशसः श्रियैश्वरस्य यादोहने अवहरणे मदनोपलेपं प्रेङ्गङ्गनार्बरुदिदोक्षणं मार्जनादो गायन्ते चैनम् अणुरक्तदियः अश्वकण्ठ्यो धन्य प्रजश्रेयः उरुक्रमचित्तयाणाः प्रादुर्भजातः आविशतश्च असायं गोभिः समः कणयतो अस्य निशम्य वेणम निर्गम्य दूर्णमबलः पदे भूरि पुण्यः पश्यन्ति सस्मितमुखं सदयावलोकम् एवं प्रभाषमाणसुः श्रीशो योगेश्वरो हरिः सत्रं हन्तुं मणचक्रे भगवान् भरतशभः सपयः स्त्रीगृहस्तत्वा वत्रस्नेह शुचा आदुरौ पितरौ अन्वदप्येदम बुद्धयोर् अबुधवो फलं बलम दयस्तः नियुक्तं विविधैर् अर्चितेतरो युतादे यथान्योल्यं तदेव फलमुष्टिकौ भगवद्गात्रनिष्पाते वज्रनिष्पेषनिष्ठुरैः चाणुरः पज्यमाणाङ्कुः मुहुर्क्लाणीम् अवापः स श्येनवेख उत्पत्तिः मुष्टिकृत्य कलापभौ भगवन्तं वासुदेवं कृतः वक्षस्य पादतं नाचल तत्प्रहारेण मलाहद इव त्रिपः बाह्वनिकृत्य चाणुरं बहुशो भ्रामयन् हरिः गोपृष्ठे बोधयामास दर्शः क्षीणजीवितं प्रशस्तकल्पके शस्त्रक् इन्द्रध्वज इवावदत् तदैव मुष्टिकः पूर्वं स्वमुष्ट्या अभिहदेन वै बलवत्रेण परिणः तलेनाभिहदो वृषं प्रवेविदत्स रुद्रम उत्वमन् मुहुदोत्थितः वसुः अबोधुर्युवस्ते पादाहदेवाङ्ग्रिवः ततः कूडम् अणुप्राप्तं रामप्रहृतं वरः अवधिलीलया राजन् सावक्त्यं वाममुष्टिना दर्ह्यवहि सलः कृष्णपादापहद शीर्षकः त्रिधा विधिर्नस्तोषलः उपापभिः निवेदितुः चाणूरमुष्टिके कुडेः सले दोषलगे हदे शेषः प्रदुत्तवुर्मल्लाः सर्वे प्राणपरित्सवः गोपाणभयस्यान् आकृष्य दैः संसृज्य विजहृतुः आद्यमानश्चतुर्यशो वल्कन्तौ रुदनोपरौ जनापचहृषुः सर्वैः कर्मणः रामकृष्णयोः हृदय कंसं विप्रमुख्यः साधवः साधुसत्विधिः हदेषु पल्लवर्येषु ऋतुदेशश्च भोजरात् न्यवारयत् स्वदुर्याणिः वाक्यं चेतमुवाचः यत्सारयत तत्कृतः वासुदेवात्मजौ पुरात्
धनम हरदोपणम नंतम पत्नी दुर्मदिम वसुदेवस्तु गुरु दुर्मदः हन्यताम आस्पसत्तम आस्पसत्तमः वक्रसेन पिता चाभिः साणुखः परवक्षः एवं विगतमाणे वै कंस प्रकविदो अव्ययः लघिक्नोत्पत्त्या दरसः मंचमुत्तुंगम मारुहत् अमाविशन्तमालोक्यः मृत्युमात्मन आसनात् मनस्विः सहसोत्थाय जक्रुहे स्व असि चर्मणि दं गर्कपाणिम विचिरन्तमाशो शयनं यतः दक्षिण सव्यमंबरे समक्रहित दुर्विषहो कुलतेजसा यदोरकं दक्षसुतो प्रकृक्य केशेषु चलत् किरीटं निपात्य रंगोपरि तुंगमञ्चात् अश्ववृष्टात् स्वयं अब्जनाभः पवात विश्वासय आत्मतन्त्रः तं संबरेत विषकर्षभूमः हरिद्यदेवं जगदो विपश्यतः हाकेति शब्दः सुमहंस तदाभूत् उदीरितः सर्वजनैः नरेन्द्र स नित्यतोत्विग्नधिया तमेश्वरं विवन्न वदन् वा विसृन् स्वपन् श्वसन् यदस चक्रायुधम् अक्रदो तदश चक्रायुधम् अक्रदो यस्तदेव रूपं तरपापमाप अस्यानुजः प्रातराष्टः कंगन्यक्रोध कार्यः आप्यतावन् अभिकृप्ता प्रादुर्निर्वेशकारिणः तदादिरवसांस्तु संयत्तान् रोहिणी सुतः अहन्न परिकमुत्यम्यः पशुनिव मृगादिपः एतत्तुन्दुभयो व्यग्निः ब्रह्मे सात्याः विभूतयः पुष्पैः किरन्तस्तं प्रेतः ससंसुर् नन्द्रुतो स्त्रियः देशंश्रयः महाराजः सुखन् मरणदुःखिताः तत्राभियोर्पणिक्तन्त्यः शीर्षन् अश्रुविलोचनाः शयानान् वीरशय्यायां पाणिन् आलिङ्क्य शोचतिः विलेपः स्वस्वरं ताजः विसृजन्त्यो मुहुःशुचः हा नाथ प्रियधर्मज्ञः करुणानाथवत्सल त्वया हदेन निखता वयन्ते सगृहप्रजाः त्वया विरहिता पत्या वर्यं पुरुषशवः न सोऽप्यते वयमेव निवृत्तोत्सवमङ्गला अनागसां त्वं बोधनं कृतवान् द्रोहमुल्पणं तेन मां वो दशां देदः बोधदृको लभेद सर्वेषां इह बोधानं यशहि प्रभवाप्ययः गोप्त च हलवत्यायी न क्वचित् सुगमेदते शिशुवाच राजयोषित आस्पास्यः भगवान् लोकपावनः यामाहुर्लौकिकं संस्थां हदानं समहारयत् मातरं प्रथमं शैवः मोचयत्पाद वन्तनात् कृष्णरामं भवन्तादेः सरसा अस्पृश्य पादयोः देवकी वसुदेवश्च विज्ञायः जगदीश्वरौ कृतसम्बन्तनौ पुत्रौ सस्पजातेन शङ्कितौ श्रीहरिण इति श्रीमद्भागवते महापुराणे परमस्य संहितायां दशमस्कन्धे पूर्वते कंसवधो नाम चतुश्चत्वारिंशत्ययः श्रीहरे नमः शरणं गोपिका जमनस्मरणं गोविन्द गोविन्द आदपञ्चचत्वारिंशत्ययः शेषगोवाच पितरः उपलब्धार्थो विदित्वा पुरुषोत्तमः महाबोधिति निजां मायां तदा न जनमोहिनीम् उवाच पितरः वेत्य साक्रज सात्पतर्षभः प्रश्रयापणदः प्रीणन्नम्ब तादिति सादरम् आस्पत्तो युवयोस्ताद नित्योत्कण्डितयोरपि बाल्यबहुण्ड कैशोराः पुत्राभ्याम् अभवन् क्वचित् न लब्धदैव हतयोर्वासो न भवतन्तिके यां बालपितृगेहस्थः विन्दन्ते ताडिता मुदम सर्वत्र सम्भवः देहे जानितः प्रभोषितो यतः न द्वयोर्यादि निर्वेशम पितृमत्य सदायुषः यास्तयोरात्मजः कल्पः आत्मनः चैतन्येन च नित्यं न तत्यार्थं प्रत्यस्वमं समखादयन्ति हि मातरं पितरं प्रत्यं पाज्यं सत्यं सुतं शिशुं गुरुं विप्रं प्रपन्नं च कल्पो अभिप्रश्वसन् मृतः तन्नावकल्पो यो कंसन् नित्यमुत्विग्नचेतसोः मोघमेधे व्यतिक्रान्तः दिवसः वामनच्युतोः तत्र शन्तम् अर्हतस्ताद् मातर्नौ परतन्द्रयोः अहृवधुर्वाम सशोषां क्लिष्टयोर्दुर्हृदा पृषं शिशुवाच इति माया मनुष्यस्य हरेर्विश्वात्मनो गिरा मोहितौ अङ्गमारोप्यः परिष्पज्य आपदुर्मुदं सिञ्चन्तौ अश्रुताराभिः स्नेहभाषेण चावृतौ न किञ्चितो चतुराचन् बाष्पकन्तौ विमोहितौ एवम् आश्वास्य पितरः भगवान् देवकी सुतः मातामहं दोक्रसेनं यदनम् औरनृपम् आह चास्मान् महाराजः प्रजाश्चाज्ञाप्तुम् अर्हसि
पश्चाज्ञाप्तुम् अर्हसि ययादि सावत् युधिभिर्नासितव्यं प्रवासने मयि प्रत्यय उपासिने भवतः विभूतादयः बलिं हरन्ति अवनतः किमुदान्ये नराधिपः सर्वान् स्वान्यादिं सम्बन्धान् दिग्भ्यः कंसभयाकुलान् यद्वृष्ट्यान्धकं मधुदासार्ह कुहरादिकान् सभाजितान् समास्वास्य विदेशवासकर्षितान् न्यवासयत् स्वकेशवित्तैः संस्तप्य विश्वकृत् कृष्णसङ्घर्षण भुजगुप्तः लप्तमनोरथः गृहेश्वरे बृहसिद्धः कृष्णराम कथच्करः वेक्षन्त अहरः प्रीताः मुहन्तपतनाम्बुजं नित्यं प्रमुदं श्रीमत् सदयस्मिद वीक्षणं तत्र प्रपयसो अभ्यासन् जीवाणो आदिपलोचसः पिबन्तः अक्षरमुहन्तस्य मुखाम्बुजसुतां मुहुः अदनन्तं समासत्य भगवन्ते विकसितः सङ्घर्षणस्य राजन्च परिष्वज्येदमोचतुः पितर्यवाप्यं स्निग्धव्यम् अभोषितौ लालितौ प्रशम पितुरप्यधिकः आत्मजेष्वात्मनो अभिः स पिता स च जनिः यौ पुष्पितम् स्वपुत्रवत् शिशुन बन्धुभिर्वोत्सृष्टान् नहल्पैः पोषरक्षणे यादियोगं प्रशंसातः वयं च स्नेहदुःखितान् न्यादिन्वः द्रष्टुमेष्यामः विदाय सुहृतं सुखम एवं शान्तय्य भगवान् नन्तं सव्रजमच्युतः वास अलङ्कार कोऽप्याच्यैर्हर्षयामास सादरम् इत्युक्तस्तौ परिष्वज्जनन्दः प्रणयविह्वलः पूरयन् आशुभिर्नेत्रैः सह गोपैर्प्रचं ययोः अधसोरसुधो राजनपुत्रयोः समकारयत् पुरोदशा ब्राह्मणश्च यदावत् ध्वजसंस्कृतिं तेभ्यः तक्षणः गावः रुक्ममालः स्वलङ्कृतेभ्यः सम्भुज्य वसवत्सः सोममालिनी या कृष्णरामजन्मक्षये मनोदत्त महामतिः ताश्चात् अदात् अनुस्मृत्य कंसेन आधर्मदो हृदाः ततश्च लप्तसंस्कारः त्रिजत्वं प्राप्य सुब्रतो गर्गात् यदुकुलाचार्यात् गायत्रम् प्रथमास्थितौ प्रभुः सर्वविद्यानां सर्वज्ञ जगदीश्वरः नान्यस्तामलज्ञानाम् ऊहमाणो नरे हितिः अदो गुरुकुले वासमिच्छन्तौ उपजग्मधुः हास्यं शान्तिपणिं नाम ह्यवन्तिपुरवासिनम् यदोपसात्य दौतान्तौ गृहः वृत्तिमणिन्तितां राहयन्तौ वेदौ स्मः भक्तिः देवमिवातृतौ दयत्वच परस्तुष्टः सत्तभावानुवृत्तिभिः प्रवच वेदान् अखिलान् संगोपनिषदो गुरुः स रहस्यं धनुर्वेदं धर्मं न्यायं पदांस्तथा तया चान्पेक्षिकीं नित्यं राजनीतिं च षट्पितां सर्वनरवरश्रेष्ठौ सर्वविद्याप्रवर्तकौ सकुलनिखतमात्रिणः तौ जगृहदुर्नृप अहोरात्रश्चतुष्षष्ट्यां संयत्तौ धावति कला पुरदक्षिणया आचार्यं छन्दयामास दुर्नृप त्वजस्तयोस्तम महिमानम् अद्भुतं संरक्ष राजन् अधिमानुषिं मदिम् सामन्त्र्यपत्न्या स महार्णवे व्रतम बालं प्रभासे वर्यां बभूवः तदेत्यतारुह्य महारथो रथम प्रभासमासाद्य दुरन्तविक्रम वेलामुपप्रत्यः ऋषि तदुक्षणं सिन्धुर्वितत्वार्हणम् आहरत्तयोः तमः भगवनाशो गुरुपुत्रः प्रतीयतां स्व आशाविहत्वया ग्रस्तः बालको महोदुर्मिना समुद्रवाच नैव हाश्रमहं देवः दैत्यः पञ्चजनो महान् अन्तर्जलशरः कृष्णः सङ्गरूपधरो असुरः आस्ते दिनः हृदो नूनं तच्युत्वा सत्परं प्रभो जलमाविश्य तं हत्वः नावस्यत् उतरे अर्भगम तदङ्गप्रभुवं सङ्गमातायः रतमागमत् तदा संयमनीं नाम यमस्य तैदं पुरीं गत्वा चलत्र सङ्गं प्रदत्मौ सहलायुधः सङ्गनिह्रातमाहन्य प्रजा संयमनो यमः तयोः सपद्यं महतिं चक्रे भक्ति उपबृंहिताम् उवाच अवनतः कृष्णं सर्वभूताशयालयं लीलामनुष्य हे विष्णुः यवयोः करवाम किं श्रीभगवानुवाच गुरुपुत्रम् इहानिदं नजकर्म निबन्तनम् आनयस्व महाराजमच्चासन पुरस्कृतः अदितेनोपमानितं गुरुपुत्रं यदुत्तमं तत्त्वा स्वगुरवे भूयो वृणेष्वेति तमूचदुः गुरुर्वाच सम्यक् संवादितो गुरुर्वाच सम्यक् संवादितो वत्सः भवद्भ्यां गुरुनिष्क्रियः कोण युष्मत् तिदगुरोः कामानम् अवशिष्यते तच्छतं स्वगृहं वीरः कीर्तिर्वामस्तु पावनि छन्दांसि यातयामानि
भवन्त्विह परत्रश गुणैवम् अनुज्ञातो तदेन अनिल संरंहसा तदेन अनिल रंहसा आयुध स्वरम तारः पर्जन्य ननदेन द्वै समनंतन प्रजा सर्वा तस्म रामजनातनो अवश्यन्त्यो बह्वहानि नष्टलब्धधना इव बह्वहानि नष्टलब्धजना इव अपश्यन्त्यो बह्वहानि नष्टलब्धजना नष्टलब्धधना इव श्री हरि नमः शरण गोपिका गोविंदा आदुषट् चत्वारिंशत् सत्यः शिशुवाच ऋषीणां प्रभुः पंथो मंत्री कृष्णस्य दैत्यसखः शिष्यः बृहस्पतिः साक्षात् उत्तमः बुद्धिसत्तमः तमः भगवान् पृष्ठं भक्तमेकान्तिनं क्वचित् गृहीत्वा पारणपाणिं प्रपन्नाति हरो हरिः क्वचित् वचन सव्यः पितरौ प्रीतिमावह गोविणं मद्वयो गादिं मत्सन्देशैर्विमोचयं तन् सा दा तन्मनस्का मत्प्रणमदत्ते त्यक्तदेहिकः मामेव इदं पृष्ठमात्मानं मनसा गताः ये त्यक्तलोकधर्मस्थः मतत्ते तन् विपर्ण्यहं मयि दः प्रेयसं पृष्ठे दुरस्थः गोकुलस्त्रियः स्मरन्त्य अंगविमुख्यन्ते विरहोत्कण्ड्यं विकुलः धारयन्ते अधिकृच्छनः प्रायः प्राणान् कदञ्चनः तत्यागमनसन्देशबल्लभ्यो मे मतात्मिकाः शिशुवाच इत्युक्तवत्तवराजन सन्देशं भर्तरात्रतः आदाय रथमारोह्य प्रयुः नन्दगोकुलं प्राप्तनन्दप्रजं श्रीमान् निलोचति विभावसौ चन्नयानः प्रविशतां पशुनं कुररेणुभिः वासिदत्तः अभियुत्यद्भिर्नातिदं वासिदत्ते अभियुत्यद्भिर्नादिदं सुष्मिभिर्वृषैः धावन्तिभिश्च वाशाभिरुदोपारिः स्ववत्सकान् इतस्ततः विलङ्गद्भिर् गोवत्सैर्मण्डितं स्थितैः कोदोः सप्तभिरापं वेरणं निस्मरणेन च गायन्तिभिश्च कर्मणिः सुपाणिः बालकृष्णयोः स्वलङ्कृताभिर्गोपिभिर्गोपश्च सुविराजितम् अग्न्यार्क अदिति गोविप्रं पितृदेवार्चनान्तितैः देवदेवश्च माल्यश्च गोवा वासीत् मनोरमः सर्वतः पुष्पितवनमत्वचालिकुलनादितं हंसकर्णवाकिर्निः पद्मसन्ध्यश्च मण्डितं तमागतं समागम्य कृष्णस्यानुचरं प्रियं नन्दप्रियः परिष्कजः वासुदेव अधिया आचयन्ते भोजितं परमानन्दः सभ्यष्टं सखशिवौ सुगम कदश्रमं पर्यपृच्छत् पादसंवाहनादिभिः कच्चिदङ्गं महाभागः सगानः सुरनन्तरः आस्ते कौशल्यवत्यात्यैर्युक्तः मुक्तः सुहृतः दिष्टकं सातपाभः साणुकस्पेन पप्पणः साधनं धर्मशीलनं यदनः चित्वेष्टि यः सदा अविस्मरदिनः कृष्णः माधवः सुहृद सगेन वावण प्रतिमचात्मनादम गावो वृन्तावनं गिरिमें अप्यायासिदे गोव्यतः स्वजनान् सखोदीक्षितं दर्शितरक्ष्याम तत्पत्रं जनसं स्वस्मितेक्षणं तावग्निर्बाधवर्षाश्च वृषसर्पाश्च रक्षितः दुरत्ययेभ्यो मृत्यभः कृष्णेन सुमहात्मना स्मरदं कृष्णवीर्याणि लीलापाङ्गनिरीक्षितं हसितं भाषितं चाङ्ग सर्पान् शिथिलाक्रियः सरिच्छैलपणोत्तेशान् मुहन्तवदभूषितान् आक्रीडानि क्षमाणानां मनोह्यादि तथात्मताम् अन्यकृष्णं च रामं च प्राप्ताभिः सुरोत्तमं स्वर्णं महदत्ताय गर्गस्य वचनं यतः कंसं नाहायुधप्राणं मल्लौ गजपतिं यतः आवदिष्टं देळयैवः पशुनिव मृगादिपः तालत्रयं महासारं धनुर्यष्टिमिवो इवेपराट् पवञ्चैकेन हस्ततः सप्ताहम् अददात् गिरिं प्रलम्बतेन अरिष्टस्तु तृणावर्तो बहातियः दैत्यासुरासुरजितः हदा येन लीलया शिशुवाच इति संस्मृत्य नन्दः कृष्णानुरक्तदिः अत्युत्कण्ठ अभूद्दृष्टिं प्रेम प्रसरविह्वलः यशोदा धन्यमानानि पत्रस्य चरितानि च शृण्वन्त्य अशृण्यवा साक्षित् स्नेहस्नुत पयोतर तयोरत्तं भगवतिः कृष्णे नन्द यशोदयोः वीक्षानुरागम परमं नन्दमाहोत्तवो मुदा उतवाच युवान् श्लाघ्यतमो नूनं देहि नाम हिमाणतः नारायणे अखिलगुरौ यत्कृता मदिरितृषि एतो हि विश्वस्य च विवेचयोनि राममोहन्तः पुरुषप्रधानम् अन्वीयबोधेश विलक्षणस्य ज्ञानस्य चेषात् इमो पुराणो यस्मिन् जनः प्राण वियोगकालः क्षणं समावेश्य मनो विशुद्धं निःसृत्य कर्म संयमाशिकादिः परां पदीं ब्रह्ममय अर्कवर्णः तस्मिन् भवन्तौ अखिलात्महेतौ नारायण कारणमर्त्यमूर्तौ भावमि दत्तं नितरां महात्मने किं भावशिष्टं यवयोः सुकृत्यम् आगमिष्यत्यादीर्घेन
हारेण बचमच्युतः प्रियम वेदास्कृतिः पितृभगवान् स्वात्पदां पतिः सात्वः कंसं रङ्गमध्ये प्रदीपं सर्वसात्पदां तदा हवः समागत्य कृष्णः सत्यं करोति तत् मागित्यतम महाबाहो दक्षतः कृष्णमन्तिगे आन्ध्रप्रदेशस्य बोधानमास्तेः ज्योतिर्वैदसि न ह्यस्यास्ति प्रिय कश्चन अप्रियो वास्त्यमानिनः नोत्तमनादमनाभिः समानस्य समो अपि वा न माता न पिता तस्य न भार्या न सुदातिः नात्मीयो न परश्चाभिः न देहो जन्म एव च न चास्य कर्म वा लोके सदसन्मिश्रयोनिषु क्रीडते स्वाभिः भागनं परित्राणाय कल्पते सत्त्वं रजस्तम इति भजते गुणं गुणान् क्रीडन्नधीतो अत्र गुणैः सृजत्यवधि हन्ति च यदा भ्रमरिकार्तृष्ट्या प्राम्यदेव महीयदेः चित्ते कर्तरि तत्त्वं कर्ते बाहुन्तिया स्मृतः एवयोर्येव नैवायम् आत्मजः भगवान् हरिः सर्वेषाम् आत्मजः ह्यात्मः पिता माता स ईश्वरः दृष्टं सुदं बोधभवत् भविष्यत् स्तास्नुश्चरिष्णुर्महदल्पकं च विनाच्युतात् वस्तुतरां न वाच्यं स एव सर्वं परमात्मबोधः एवं निशासा प्रबुद्धव्यतीत नन्दस्य कृष्णानुचरस्य राजन् गोप्यः समुत्थाय निरूप्य देवान् वास्तुन समुच्य ततिन्यमन्तन् तादेव दीप्ते मणिवीर्विरेजु अर्जुन तादेव दीप्ते मणिवीर्विरेजु रज्जुर्विकर्षत् भुज कंगणसजः चलनितम्बस्तनं हारकुण्डलत् तुषर्कबोलारुण कुङ्कुमाननाः उद्गायदीनाम् अरविन्दलोचनं व्रजङ्कनानां दिवमस्पृशत् त्वनिः तत्र निर्बन्धन शब्दमिश्रितो निरस्यते केन निशाम् अमङ्गलम भगवत्यदिते सूर्यः नन्दत्वारि वृषभसः दशभरतम साधु गम्भव कस्यायमिति चापुरवन्ने आगतः किं वः यः कंसस्य आत्मसाधकः येन निधो मधुपरिं कृष्णः कमललोचनः किं साधयिष्यत् अस्माभिर्भर्तुः प्रेतस्य निष्कृतिं किं साधयिष्यत्यस्माभिर्भर्तुः प्रेतस्य निष्कृतिं यदि स्त्रीणां वदन्तीनाम् उत्तमो अहत् कृदाक्षणिकः श्री नम शर्म शर्म गोपिका जमनस्मरण गोविंद गोविंद अध शब्द चत्वारं सत्यः श्रीशुगोवाच तां वीक्ष्य कृष्णानुचरं श्रीशुगोवाच तां वीक्ष्य कृष्णानुचरं व्रजस्त्रीः प्रलम्बबाहुं नवकञ्चलोचनं पीताम्बरं पुष्करमालिनं रसत् मुखारविन्दं मणिमृष्टकुण्डलं सुचिस्मिताको अयम् अविच्छेदर्शनः कुतश्च कस्याच्युत वेशभूषणः इति स्म सर्वः परिबभ्रुरुत्सुकास्तमुत्तमश्लोक पदाम्बुजाशयम् तं प्रशयेन अवनता सुसत्कृतं सव्रीडहास्यक्षणं सुन्दृतादिभिः रहस्यवृच्छन् उपविष्टमासने विज्ञाय सन्देशहरं रमापतेः जानीमस्त्वं यदुपतेः पार्षदं समुपागतं पत्रः प्रेषितः पितृभवान् प्रियचिकीर्षया अन्यदा गोप्रते तस्य स्मरणीयं च चक्ष्महे स्नेहानुबन्तो पन्तलम मुनिरवि सुदस्त्यजः अन्येषात्तकृता मैत्रिः यावदत्त विडम्बणम् अम्बिस्तेषु कृता यत्वत् सुमनस्तेव षट्पतिः निस्वं त्यजन्ते कनिका अल्पं द्रौपदीं प्रजः आदितविद्या आचार्यं मृत्युजः तत्तदक्षिणं खगाविदफलं पक्षं भुक्त्वा चादितयो गृहं तक्तं मृगस्तदारण्यं चारभुक्त्वा रदां स्त्रियम् इति कोप्यः कोविन्ते गदवाक् कायमानसः कृष्णतोते प्रशंस्याधे उत्तवे त्यक्तलौकिकः कायन्त्य प्रियकर्मणिरुदन्त्यश्च गतह्रियः तस्य संस्मृत्य ज्ञाने कैशोरबाल्ययोः हासिन्मधुकरं दृष्टः ध्यायन्ति कृष्णसङ्गमं प्रियप्रस्तापितं चोदम कल्पयित्वेदमब्रवीत् गोप्युवाच मधुबकिदवपन्तो मा स्पृशां कृंसपत्न्यः कुशविलुलितं माला कुङ्कुम स्मर्शुभिर्नः अहद मधुपतिस्तन्मणि मानिनीनं प्रसादं यद् सदसि विडम्ब्यं यस्य तूतस्तमितृक् सकृदादर सताम स्वां मोहिनीमय पाययित्वा सुमनसैवः सत्यस्तत्यजे अस्मान् भवतृक् परिचरते कथं तत्पादपद्मं तु पद्मः यविबधः क्षृतचेदा उत्तमश्लोकजल्पैः किमिह बहु षडङ्ग्रे कायसित्वं यदूनाम् अधिपतिम् अगृहाणम् अकृतो नः पुराणं विजयसगसगीनां गीयतां तत्प्रसङ्गः विजयसगसगीनां गीयतां तत्प्रसङ्गः शबिदकुचरुजस्तेः कल्पयन्तिष्टमिष्टाः दिव्यपुविचरसायमका श्रेयस्तद्दुरावः
कपड़रुचिरः सब्रु विजृम्भस्य यास्युः चरणरज उपास्ते यस्य बोधिर् वयं का अभिचक्रमण पक्षे ह्युत्तम श्लोक सप्तः रसुज सरसिपात व्यत्यहं चाडिकारिर् अणनय विदुषस्ते अप्यत्य दौत्यैर्मुहुन्तात् सकृत इह विशिष्टा पत्यान्य लोका ऋषत् अकृतचेताः किं नु सन्देयमस्मिन् मृगीरिव कवीन्द्रं बिभ्यतः लुप्तधर्मः श्रीमकृत विरोभं सृजतः कामयानां बलिमपि बलिमत्पाव्यष्टयत् त्वांशवत् यस् तदलम् असिद सख्य दुष्टजस्तत्कदार्थः यत् अनुचरितलीला कर्णपीयूष विप्लुट् सकृत अदन विदूत त्वन्तधर्मा विनष्टः सपदि गृहकुटुम्बं दीनमुत्सृज्य दीनः बहवैः विहङ्गा चक्षुषर्जं चरन्ति वयं मृतमिव जह्याव्याहृतं शतदानः वयं मृतिमिव जिह्मव्याहृतं शतदानः कुलिगरदमिवाक्यः कृष्णपत्पो हरिण्यः तत्र असकृत्य तन्नखस्पर्शति स्मररुच उपमन्त्रिन् तत्र असकृत् एतत् तन्नखस्पर्शतीव्रं स्मररुच उपमन्त्रिण वन्यताम् अन्यवार्ता प्रियसखपुनराखा प्रेयस प्रेषित किम वर्यः किमुरुन्ते माननीयो असीद् मे अंग नयसे कदमिहास्मान् दस्त्यजत्वन्तपार्श्वं सदतं वरस्य सौम्यः श्रीर्वधुर् साघमास्ते अभिपदं मधुपुर्जाम् आर्यपुत्रो अधुना अस्ते स्मरति स पितृगेहान सौम्यः पन्तुंश्च गौपाण्य क्वचिदवित्स कदा न किङ्करी नाम कृणीदे भुजम् अहुरु सुगन्तम मुत्यातास्यत् कदानु मुत्यातास्यत् कदानु शिशुवाच अदोत्तव निसंजैवं कृष्णतत्सनरालः सान्त्वयन् प्रिय सन्देशर् गोभिरिदम् अभाषत सान्त्वयं प्रिय सन्देशे गोभिरिदम् अभाषत उतोवाच अहो योऽयं स्म पुत्रात्ता भवत्यो लोकपूजिताः वासुदेवे भगवती यासम् इत्यर्पितं मनः दानव्रत तवो होम जपस्वाध्याय संयमिः श्रेयोभिर् विविधचार्यः कृष्णे भक्तिर्हि सात्यतिः भगवत्युत्तमश्लोके भवतीभिरनुत्तमः भक्तिप्रवर्तिता दृष्टः मुनीनामपि दुर्लभः दृष्ट्या पुत्रं पदिं देहान् स्वजनान् भवनानि च यत्वा वृणीत यूयं तत् कृष्णाख्यं पुरुषं परम सर्वात्मभाव अधिकृतः भवतीनाम् अधोक्षजे निरहेन महाभाग महानमे कृतः श्रूयतां प्रियसन्देशो भवतीनां सुगावः यमादाय गदो भद्रः अहं भर्तुः रहस्करः शिवहणो च भवतीनां वियोगो मे न हि सर्वात्मना क्वचित् यदा बोधानि बोधशकं वायुवाक्ने जलं महि तदाहं च मनोप्राणबोधेन्द्रियगुणाशयः सात्मन्यवात्मनात्मनः सुजः हन्यानुबालये आत्ममायानुभावेनः बोधेन्द्रियगुणात्मनः आत्मः ज्ञानमयः सुप्तः यदुक्तो गुणान्वयः सुषुप्तिस्वप्नजागृतिर्मायावृत्तिभिरय्यते येनेन्द्रियार्थान् ध्यायेते वशः स्वप्नवदुत्थितः तनिरन्त्यातीन्द्रियाणि गणितः प्रत्यपत्यतः यदन्तः समाम्नायो योगः सांख्यं मनीषिणां त्यागस्तवो तमः सत्यं समत्रान्तः इवापकः यत्त्वहं त्यागस्तवो तमः सत्यं समत्रान्तः इवापकः यत्त्वहं भवतीनां वै दूरे पथे प्रियादृशां मनसः सन्निकषत्यहं मदनुत्याणहं यया यदा दूरचरे प्रेष्ठे मन आवेश्य वर्तते स्थिरं च न तत्र चेतः सन्निकृष्टे अक्षिगोचरे मय्यावेश्य मनकृष्णं विमुक्ता शेषवृत्ति यत् अनुस्मरन्त्यो मा नित्यम् अचलान् माम् उपैष्यते या मया क्रीडता रात्र्यां मणिस्मिन् भज अस्थितः हळत्तरासा कल्याणः मा आयुर्मद्वेद्य चिन्तया शे हळत्तरासा कल्याणः मा आबुर्मद्वेद्य चिन्तया शेषुवाच एवं प्रियतमादिष्टमाहन्य प्रत्योषितः ता ऊचरुत्तमं प्रेतस्तत्सन्देशागतं तत् संदेशागतं स्मृतिः तत्सन्देशागतस्मृतिः वक्युजो दिष्ट्याखिदो अधकंस यदुनाम साणुको अगकृत् दिष्ट्याप्तिर्लब्धसर्वार्थः कौसल्यास्ते अच्युतो अधुना कश्चित् कदाकृतः सभ्यः करोति परयोषितां प्रेदिम्नः स्निग्धः सप्रीडः आसोदारेक्षण अच्युतः कदं रदिविशेषक्षः प्रियश्च परयोषितां नाणपत्यते तत्वाक्यैर्विप्रमश्चाणुभाषितः आविस्मरदेन साधु नः साधु प्रस्तुते क्वचित् कोष्ठिमत्य पुरस्त्रीणां प्राग्राम्यः स्वैरकथान्तरे
ता किं निशः स्मरति आसु ततः प्रियाभिः वृन्दावने कुमुदकुन्द शशाङ्करम्ये हेम चरणनोपर रासगोष्ठ्याम् अस्माभिरीडित मनोज्ञ कदाचित् अप्यशयति दासस्तप्ता स्वकृतिया शुचा सञ्जीवयन् नो गात्र यदेन्द्रो वणमबुधैः अस्मकृष्ण इह यादिः प्राप्ता राज्यो हदाहिदः नरेन्द्रकन्यावत्पाख्याप्रीतः सर्वसुहृत्प्रदः इमस्माभिर्मनोगोभिर् महात्मनः श्रीवेदराप्तकामस्य क्रियादत्तः कृतात्मनः परं सौख्यहितैरस्यम स्वैरण्यप्याह पिङ्गला तज्जानते नाम नः कृष्णे हताप्यासा तुरत्ययां उत्सहेद संयुक्तम उत्तम श्लोक संवितम अनिच्छताभिः यस्यः श्रीरङ्गन्नच्यवदे क्वचित् सरिच्चैलवनोत्तेषा गावः वेणुरपा इमेः सङ्कर्षणः सहायेन कृष्णेनाचरिता प्रभो पुनः पुनः स्मारयन्ते तन्तुकोपसुतं पद श्रीनिकेतस्तत्पदैः विस्मर्तुं नैव शक्नुमः श्रीनिकेतैस्तत्पदैः विस्मर्तुं नैव शक्नुमः श्रीनिकेतैस्तत्पदैः विस्मर्तुं नैव शक्नुमः गत्यः ललितयोदार हासलीला अवलोकनिः मात्या किला तददीयः कथं तम विस्मरामहे हे नादा हे रमानादा रचनादा आर्तिनाशना मग्नमुत्तर गोविन्द गोकुलजनार्णवात् शेषगोवाच ततस्तः कृष्णसन्देश व्यवेद विरहाद्वरः उत्तमं पोषयान् चक्र ज्ञात्वा आत्मानम् अदोक्षजम् वासकदिशन्मासान् गोविणं विदन् शुचः कृष्णलीला कथां गायन रमयामास गोकुलं यावन्त्यः नीलन्तस्य ब्रजः अवात्स्यत् समुत्तमः ब्रजौ गसमशनप्रायान् यासन् कृष्णस्य वार्तयः सरित्वनन् गिरिद्रोणी वीक्षन् कुसुमिदान् द्रुमान् कृष्णं संस्मारय निरेमः हरिदासो ब्रजौ गसाम दृष्ट्वैवमादि गोविनं कृष्णवेशात्मविक्लवम् उत्तव परमप्रीतस्तः नमस्यन्निदं जगो यदा परम धनुप्रदो भुविः गोपवत्वो गोविन्दयेव निखिलात्मनि रूढभावाः वाञ्छति यत् भवभियो मुनयो वयं च किं ब्रह्मजन्मभिरनन्तं कदारसस्य क्वेमाश्रयो वनचरी व्यभिचारदृष्टा क्वेमाश्रयो वनचरिर्व्यभिचारदृष्टाः कृष्ण क्वचैव परमात्मने रूढभावः नन्दिस्परहो अनुपजतो अविदुष अभिसाक्षात् श्रेयस्तनो जगतराज इवोपयुक्तः नायं श्रिय अंगवु इदान्तरते प्रसाद स्वर्योषितं नरेण कन्दरुचां कुतोऽन्यः रासोत्सवे अस्यः भुजदण्ड गृहीतखण्डस्तप्ताशिषां य उदकात् वृषवल्लवीनाम् आसामहो शरणरेणुर्जुषामहं स्याम वृन्दावने किमभिः कुल्मलदौषधीनां यातुश्चजन् स्वजनमाद्य पदमुच्च वेहित्वः वेजुर्मुहन्त पदवीं श्रुतिभिर्विमृक्याम यावे श्रियाच्छिदमचादिभिर् आप्तकामैर्योगैस्वरैरभि यथात्मनि रासुगोष्ठ्यां कृष्णस्य तत् बहुदश शरणारविन्दं यस्तं स्तनेषु विजहुः परिरप्यतापम् अन्ते नन्दव्रजस्त्रीणां पादरेणुम् अभिक्षसः व्यासं हरिगदोद्गीतं पुनादिः भुवनत्रयम् कृष्ण वासुदेव वंदे नन्दव्रजस्त्रीणां पादरेणुम् अभिक्षसः व्यासं हरिगदोद्गीतं पुनादि भुवनत्रयम् वंदे नन्दव्रजस्त्रीणां पादरेणुम् अभिक्षसः व्यासं हरिगदोद्गीतं पुनादि भुवनत्रयम् हरे कृष्ण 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 हरे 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 राम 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 हरे हरे गोपिका जीवन स्मरणं गोविन्द गोविन्द शिशुवाच अद गोपिरनुक्ताप्यः यशोदामनन्दमे बच्च गोवणामन्त्र्य दासर्हो यास्यान् आरुरिहे रथम् यास्यन् आरुरिहे रथम् तन्निष्कलम समासत्य नानोपायनपाणयः नन्दादयो अनुरागिणः प्रावोचन् अश्रुलोचनाः मनसो वृत्तयः नस्युः कृष्णपादाम्बुजाश्रयः वाचो अभिदायिनीर्नाम्नाम कायस्तत् ब्रह्मणादिषु वाचो अभिदायिनीर्नाम्नाम कायस्तत्ब्रह्मणादिषु कर्मभिप्राम्यमाननं यतः क्वाभि ईश्वरेच्छया मंगलाचरितर्हिर्दिन्नः कृष्ण ईश्वरः एवं सम्भाजितो गोपैः कृष्णभक्त्या रतादिभः उत्तमः पुनः आगच्छन् मधुरां कृष्णपालितां
पुनरागच्छन् मधुरां कृष्णपाणितां कृष्णाय प्रणिपत्याः भक्तित्रेकं रजोगसां वासुदेवाय रामाय रक्तेः चौबायनान्यदात् श्री हरिनव शरण गोपिका जीवन स्मरण गोविंद गोविंद आधा अष्ट चत्वारिंशत्यः श्रीशुकोवाच अधव्यक्त्याय भगवान् सर्वात्मा श्रीशुकोवाच अधव्यक्त्याय भगवान् सर्वात्मा सर्वतर्षणः सैरन्त्र्य कामदत्तायः प्रियमिच्छन् बृहं ययोः महार्कोपस्करैराट्यं कामोपायोपबृंहिदं मुक्तधाम पदाघाभे वेदान शयनासनैः द्वैः सर्वैर्द्वैः षड्गन्धर्वैर्बन्धितं गृहं तमायन्तम् अपेक्षया स आसनात् सत्यसमुत्थायैः जातसम्भ्रमः यदोपसंगम्य सहि विरचितं सभाचियामास सदासनादिभिः तदोत्तवसादतया विपूजितो नशितत्पूर्व्याम् अभिमृश्य चासनं प्रश्नाभिः त्वरणं शयनं महादनं विवेश लोकाचरितान्यनुव्रतः स मज्जनालेव दुहूलभूषण सगन्धताम्बूलं सुदासवादिभिः प्रसादितात्मोपससार माधवं सबृढलीलोस्मिदं विप्रमीक्षितः आह्यकान्तं नवसङ्गमह्रिया विशङ्कितं कङ्कणभूषिते करः प्रकृत्य सय्याम् अधिवेश्यं सामयः रेमे अणुलेपार्पण पुण्यलेशयां सानङ्गतप्त कुजयोरसस्तदाक्ष्णोर् जक्रन्त्यनन्तचरणेन रुजो मृजन्ति द्वाभ्यां स्तनान्तरगतं परिरप्य कान्तम् आनन्तमूर्तिम् अजहात् अधिदीर्घदापं सैवं कैवल्यनादं तं प्राप्तः दुष्प्रापमीश्वरं हङ्गरागार्पणेनाहो दुर्भगेदम् अयाचत आहोष्यताम् इह पृष्टः दिनानि अधिसन्मया रामस्पदोत्सहे त्यक्तं सङ्गमध्ये अम्बुर्हेक्षण दस्य हि कामवरं तत्त्वा माणयित्वा च माणतः सहोत्तवेन सर्वशः स्वधामागमदच्चितं दुरारात्यं समारात्य विष्णुं सर्वेश्वरेश्वरं योहवृणीतः मनोग्राह्यम् असत्वात् कुमुनिष्यसु अक्रूरभवनं कृष्णः सह रामोत्तव प्रभुः किञ्चित् चिकीर्षयन् प्रागात् अक्रूरप्रियकां निजा सदा नरवरश्रेष्ठान् आरात्य वीक्ष्य स्वबान्धवान् प्रत्युत्थाय प्रमोदः परिष्वज्याप्यनन्दत प्रणाम कृष्णं रामं च स दैर्याप्याभिवादितः पूजयामास विधिवत् कृतासन परिग्रहात् पादावने च निराभो दारयच्छिरसा अर्कनेन अम्बरे देव्यर खन्दर्शकभूषणोत्तमैः अर्चित्वा सरसा आनन्द्यः पादावाङ्गगतो भूमृजन् प्रश्रयावणुदाक्रूरः कृष्णराम उवाचत देष्ट्या पावो हदस्कंसः साणुकः वामितं कुलं भवत्यां पुत्रतम पश्चात् दुरन्ताश्च समेधितं युवां प्रधानपुरुषः जगद्धेदु जगन्मयो भवत्यां न विलः किञ्चित् परमस्ति न चावरम् आत्मसृष्टमिदं विश्वम् अन्वाविश्य स्वशक्तिभिः हीयते बहुधा ब्रह्मण स्वतःप्रत्यक्षगोचरम् यदा हि बोधेषु चराचरेषु मह्यादिको योनिषु भान्तिनानः एवं भवन् केवल आत्मयोनिषु आत्मतन्त्रो बहुधा विपादि शुचस्यतोल्लुम्पसि पासि विश्वं रजस्तमः सत्त्वगुणेषु शक्तिभिः न पत्यसे तत्गुणकर्मभिर्वः ज्ञानात्मनस्ते क्वच बन्धहेतुः देहात्युपादे अनिरुविदात्मात् भवो न साक्षान्न विदा आत्मनः स्यात् अदो न बन्धस्तव नैव मोक्षस्यादां हिमा निगामस्त्वयि न अविवेकः त्वयोदितो अयं जगतः हिताय यदा यदा एतपदः पुराणः वाद्यत बाहण्डपदे असद्भिस्तदा भवन् सत्त्वगुणं विपत्ति सत्त्वं प्रभो अत्य वसुदेवगृहे सत्त्वं प्रभो अत्य वसुदेवगृहे अवतीर्णः स्वांसेन भारम् अवनेतुं विहासि भूमेः अक्षहिनी सदवदेन सुरेतरांसः राज्ञाम् अमुष्य च कुलस्य यशो वितन्वन् अत्यसन वसुदयः खलु भूरिभागः यः सर्वदेव पितृभूत नृदेवमूर्तिः यत्पादशौच शरणं जगत् त्रिजगत् पुनादिः सत्त्वं जगत् गुरु अलोक्ष च यः प्रविष्टः कः पण्डितस्तपरं भरणं समीयात् भक्तप्रियात् त्रिगिरः सुहृदकृतज्ञात् सर्वान् तथा सुहृदो भजतः अभिकामान् आत्मानम् अवचयो भजत अभिकामान् आत्मानम् अप्युपचया अपचयो न यस्य दृष्टः जनार्दन भवानिकर्णः
प्रदीदो योगेश्वरैरभिः दुराभोगतिः सुरेशः चिन्त्यासुन सुदकलत्र धनाप्त चिन्त्यासुनः सुदकलत्रधनाप्त गेह देहादिमोहरसनाम भवदीयमायाम शिशुवच इत्यचत संस्कृतस्य भक्तेन भगवान् हरिः आकुलं संस्मितं प्राह गिर्भिः सम्मोहयन्निव श्री भगवानुवाच त्वं न गुरुः पितृभ्यश्च श्लाघ्यो बन्धुश्च नित्यतः वयं च रक्ष्या गोभोश्याश्च अनुगम्भ्य प्रजाहिवः भवत्पितः महाबाहनिषेभ्यः हर्षसत्तमः सयस्कामेन्द्रविर्नित्यं देवास्वार्थः न सातवः न ह्यस्मयानि तीर्थानि न देवमृत्युलामयः देवपुणन्त्युरुकालेन दर्शनादेव सातवः न ह्यस्मयानि तीर्थानि न देवमृत्युलामयः देवपुणन्त्युरुकालेन दर्शनादेव सातवः न भवन् सुहृदं वै नः शय्यान् शय्य चिकित्सयां यज्ञासार्थं पाण्डवानां कच्छस्पत्वं गजाह्वयं पितुर्युवरदे बालः सह मात्रा सुदिक्कृतः आनीतः स्वपुरं राज्ञां वसन्त इति शुश्रम देशो राज्ञां अम्बिकापुत्रो प्रातृपुत्रेषु दीनदिः समो न वर्तते नूनं दुष्पत्र वसवो अन्तदृक् अच्छ जानीहि तत्कृतम् अधुना सात्वसाद् वा वैज्ञाय तत्र विदास्यामः यथाशं सुहृदं भवेत् इत्यक्रूरं समादिश्य भगवान् हरिरेश्वरः सङ्कर्षणोत्तवाप्यां वैः संघर्षणोत्तवाप्यां वै तद स्वभवनं जयो श्री हरे नमः शरण शरण महु अभिगाजवनस्पन्न गोविंद गोविंद आदि 49 अध्यायः श्री शुगोवाच सगत्महास्तेन परम भौरवेन्द्र यशो अंकितम तदा स तत्राम्बिके यम सवेष्टम विधरम त्यक्तुदाम सहपत्रं च बाहुलिकं भारद्वाजं सगौतमं कर्णं दुर्योधनं द्रोणे पाण्डवान् सोदापरान् यदावत्तोपसंगम्य बन्धुभिर्गान्तिनी सुतः सबृष्टस्तैः सुहृत्पात्तां स्वयं च पृच्छत् अव्ययम् उवास कतिचिन्मासन् लक्ष्मः विभित्सया दुष्प्रजस्य अल्पसारस्य कलचन्दानुवर्तिनः तेजवोज बलं यज्ञं प्रश्रयादिंश्च सद्गुणान् वचानरापात्यशन् सहृदि चिकीर्षितं कथं च दातराष्ट्रैर्यत् करदानात्यापेशलम् आशके सर्वमेवस्महि प्रदा पितरयेव च प्रदातृपातरं प्राप्तम् अक्रूरम् उपसृत्यदम् उवाच जन्मरयम् स्मरन्त्यश्रुकलेक्षणा अविस्मरन्तिनः सौम्यः पितरौ प्रातरश्च मे भगिन्यः प्रातृपुत्राश्च जामयः सख्येव च प्रातरयोः भगवान् कृष्णः सारङ्ग्यभक्तवत्सलः पितृससेयान् स्मरदेः रामश्चाम्बुर्हेक्षणः सापत्नमध्ये शोचन्ते मे बृहाणम हरिणीमिव सान्त्वयिष्यति मां वाक्यः पितृहीनांश्च बालगान कृष्ण कृष्ण महायोगिने विस्वात्मन् विश्वभावनः प्रपन्नं पाहि गोविन्द शिशुभिश्चावसीदधिं नान्यत्तव पदां भजत पश्यामि शरणं दृढं विप्यतां मृत्यु संसारादीश्वरस्य अपवर्गिकात् नमः कृष्णाय शुद्धाय ब्रह्मणे परमात्मने योगेश्वराय योगाय त्वामहं शरणं गता नमः कृष्णाय शुद्धाय ब्रह्मणे परमात्मने योगेश्वराय योगाय त्वामहं शरणं गता श्रीशुगोवाच इत्यनुस्मृत्य स्वजनं प्रश्नं च जगदीश्वरं प्रारुदत् दुःखिता राजन् भवतं प्रपितामही प्रारुदत्त दुःखिता राजन् भवतं प्रपितामही समदुःख सुख अक्रूरः विदुरश्च महर्षः सान्त्वयामास दुः कुन्तीं सत्पुत्रोत्पत्ति हेतुभिः यासेन राजनमाप्यत्यः विषमं पुत्रलालसत् अवदत्त सुहृदामत्यः बन्धुभिः सौहृदोदितम् अक्रूरवाच भव वैचित्रविद्य त्वं गुरुनाम कीर्तिवर्तनः प्रादुर्युवरधे पाण्डौ अधुना आसनमस्थितः धर्मेण पालयन्नर्पि प्रजः शीलेन रञ्चयन् वर्तमानसमये स्वेषु श्रेयः कीर्तिम् अवाप्स्यसि अन्यथा त्वाचरं लोके गर्हितो यास्यसे तमः तस्मात् समत्ववर्तस्व पाण्डवेषु आत्मजेषु च नेह चात्यन्त संवासः कर्किचित् केनचित् सह राजन् स्वेनाभिः देहेन किमुः जाय आत्मजादिभिः एक प्रसोयते चन्तर्येक एव प्रलीयते एको अनुपुङ्क्तेः सुकृतमेक एव च दुष्कृतम् अधर्मोपचितं वित्तम् हरन्त्यन्ये अल्पमेधसः संभोजनीय अपदेशे जलानीव जलोगसः पुष्णादिख्यानधर्मेणः स्वपुत्यः तम् अबण्डितं ये अकृतान्तं प्रहिन्वन्ति प्राणरायः सुदातयः स्वयं किल्बिषमादः तैस्त्यक्तो नात्तकोविदः असित्तात्व विशत्यन्तं सुधर्मं विमुखस्तमः तस्मल्लोकमिमं राजन स्वप्नमाय मनोरथं वीक्ष्य आत्मना आत्मानं
वीक्ष्य वीक्ष्यायम् आत्मना आत्मानं समसन्तो बभ प्रभो धृतराष्ट्रवाच यथा वदति कल्याणीं वाच दानपते भवान् तदा नयन्न तृप्यामहे मत्यप्राप्य यथामृतं तदा वे सन्ततः संविह हृदि न स्थीयते चले उत्तराणरागविषमहे विद्युत् सौदामणि यथा यस्वरस्य विधिं कोनः वेदनोत्यन्यदा उपमाने भूमिर्भारावधारः यो अवतीर्णो यदो कुले यो दुर्विमर्श यो दुर्विमर्शपतिया अजमाय यदं सुष्वागुणान् विभजते अतनु प्रविष्टः तमो नमो दर्भबोध विहारतंत्र संसार चक्रगतिः परमेश्वराय तस्मै नमो दर्भबोध विहारतंत्र संसार चक्रगतिः परमेश्वराय शेषुवाच इत्यभिप्रेत्य नृपतिरभिप्रायं स यादवः सौर्भिः समनुज्ञातः पुनर्यदु पुरीमहात् शेषुवाच इत्यभिप्रेत्य नृपतिर् अभिप्रायं स यादवः सौर्भिः समनुज्ञातः पुनर्यदुपुरीमहात् सशंस रामकृष्णाप्यं तद्राष्ट्रविचेष्टितं पाण्डवान् प्रति गौरवेभ्यः यदत्तं प्रेषितः स्वयं इति श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसहस्रं पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे एकोनपञ्चाशत्तमोऽध्यायः समाप्तमिदं दशमस्कन्धस्य पूर्वार्धं श्रीकृष्णार्पणमस्तु श्रीहरे नमः शर्म शर्म गोपिका अर्जुनस्मरणं गोविन्द गोविन्द श्रीरामार्पणमस्तु இதோட பூர்வார்த்தம் முடியுது. அதுக்கப்புறமா உத்தரார்த்தம் பாராயணம் பண்ணோம். சிதாபதே ராம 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 ராம் ராம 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 ராம் ராம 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 ராம் ராம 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 ராம் ராம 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 ராம். இதுல ருக்மிணி கல்யாணத்தோட பூர்த்தி பண்ணணும். அதான் அஞ்சாவது நாள் பூர்த்தி ருக்மிணி கல்யாணத்தோட. அப்புறம் ஆறாவது நாள் அம்சாக்கியானம். அப்புறம் ஏழாவது நாள் பூர்த்தி 12 ஸ்கந்தம் பூர்த்தி. நாம சங்கீர்த்தன எஸ் சர்வ பிராணாசனம் பிரணாமத்து குஷமன தம் நம ஹரிம் பரம் அந்த ஸ்லோகத்தோட பூர்த்தி. சரி, பழைய பாராயணம் பண்ணலாமா? ஓம் நமோ பகவதே வாசுதேவாய. ஸ்ரீமத் பாகவத மகாபாரணம் दशमस्कन्धः उत्तरार्धः अथ 57 श्री हरे नमः शर्म शर्म गोपिका जीवनस्मरण गोविन्द गोविन्द अथ 57 शेषुवाच अस्ति प्राप्तस्य कंसस्य महेश्वर भरतशभः मृते पत्रे दुःखते येदस्म पितुर्गृहान् पितृ महदराजायः जरासन्ताय दुःखिते वेदयन् चक्रतः सर्वम् आत्मवैदव्यकारणं सदत् अप्रियमागन्यः स्वगामर्षयुधो नृपः अयादेवी महिं कर्तुं चक्रहे परमोद्यमम् अक्षहिनिभिर्विंशत्या दृश्यभिश्चापि सम्प्रतः यदुराजतानि मधुरं न्यरुणत् सर्वतो दिशं निरीक्ष्य तत्फलं कृष्णं तद्वुत्वेलमिव सागरं स्वपुरं तेन संवृत्तं स्वजनं च भयाकुलं चिन्तयामास भगवान् हरिः कारणमानुषः तद्देशकालानुगुणं स्वावतारप्रयोजनं हनिष्यामि बलं चेतत् विभारं समाहितं माकदेन समानितं वर्ष्याणां सर्वभूपजम अक्षहिनिभिः संख्यातं बडस्वरद कुञ्जरिः मागधस्तु हन्तव्यः भूयकर्ता बलोद्यमं एतदत्तो अवधरायम भूभारहरणाय मे संरक्षणाय साधनं कृतः अन्येषां पदायच्च अन्यभिः सर्वसक्षायै देहसम्भ्रियते मया विरामयाप्यधर्मस्य कालः प्रबोधः क्वचित् एवं अध्याये गोविन्द आकाशत् सूर्यवचसो तदा उपस्थितः सत्यः ससुतौ सपरिच्छदः आयुधानि च दिव्यानि पुराणानि यदृच्छया प्रश्वतानि ऋषिकेशः सङ्कर्षणमदाब्रवीत् पश्यार्ये व्यसनं प्राप्तं यदनं त्वापतां प्रभो एष ते रदा आयाधः आयुधानि च यानमास्ताय जह्येदत् व्यसनात् स्वानुसमुत्तर एदर्थं हिनौ जन्मः साधनामेष सर्वकृत् 23 भूमिर्भारम् अभागुरु एवं सम्मंत्रित असत्सौ दंसितव रदिनौ पुरात् निर्जक्पदः स्वायताट्यौ बलेन अल्पयसा आवृतव संगम तत्त्वं विनिर्गत्य हरे दारुक सारथिः संगम तत्त्वं विनिर्गत्य हरे दारुक सारथिः अदा बुद्ध परसैन्यानां हृदये चित्रासवे बुधो परसैन्यानां हृदये वित्रासवे बुधो तावाह माहुद भिक्षहे कृष्णः पुरुषादम न त्वया योत्तमिच्छामहे बलेनैहेन तज्जया गुप्ते त्वया मंत्रन योचे या हि पन्तुहन् तव राम यदि सत्तः युत्यस्व धैर्यमुत्वः यत्त्वा मच्चरिच्छिन्नं देहं स्वर्या हि
मां जहि शिवहणो च नवैश्वरा विकर्तन्ते दर्शयन्त्येव पौरुषम न कृष्णिव वच राजन आदरस्य मुमुषरः शिशुवाच जरासुतस्तौ अभिषत्य माधवो महाबलोकेन बलीय सावरणोत् ससैन्ययानध्वजं वाजसारथिः सूर्यानलो वायुरिवाप्ररेणुभिः सुवर्णदालध्वज चिक्ष्णितौ रथौ अलक्ष्यन्त्यौ हरिरामयोर्मृदे स्त्रियः पुरा अट्टालग हल्म्य गोपुरम समार्षिता सममुखो सुचार्चिताः हरे परानेक पयो मुखामुखो शिले मुखात्युल्पण वर्षपीडितम स्वसैन्यमालोक्य सुरासुरार्चितम व्यस्फूर्जयच्चार्ग सरासनोत्तमं कृष्णन निषङ्गदत सन्ददक्षरान् विकर्ष्य मुञ्चन् चितबाणभोगान् यक्षरथं कुञ्जर वाजपत्येन निरन्तरं यत्पत् अलादचक्रं निर्बणकुम्भः कर्णो निपेदुर् अनेकशो अस्तः सरभक्तकन्तरः तदा हतास्पत्य च सूदनायकः पदादयच्छिन्नभुजोरुकन्तरः सञ्चित्यमाण त्रिपदेव वाचनाम् अङ्गप्रसूदः शतसो असृगापकाः भुजा हयपुरुष शीर्षकच्छपा हतत्रिपत्रिप हयग्रहाकुलः करोर्मीनः नरकेशशैवल धनुस्तरङ्गायुध कुल्मसङ्कुलाः अचुरिका वर्तभयानका महामणिप्रवेगा वर्णाश्म सर्गराः महामणिप्रवेगाभरणास्म सर्गराः प्रवत्यदाभिर्भयावह मृते मनस्विनं हर्षकरिः परस्परं विनग्नदारेण मसलेन दुर्मदान् सङ्घर्षेण अपरिमेय तेजसा परं तदङ्कार्नव दुर्गभैरवं दुरन्तभारमहदेन्द्र पालितं क्षयं प्रणीतं वसुदेव पृथयोर्विक्रीडितं तज्जगदीशयो परम स्थितद्भवन्तं भुवनत्रयस्यः समीहते अनन्तगुणः स्वलीलया न तस्य चित्रं परपक्षनिग्रहस्तथापि मर्त्यान् वितस्य वर्ण्यते जह्रविरदं रामः जरासन्दं महाबलं हतानिक अवशिष्टासुम सिंह विवौचसा नत्यमानं हदारातिमपासे वारुणमाहलुषिः वारयामास गोविन्दस्तेन कार्यचिकीर्षया स मुक्तो लोहनादाप्यम विरडोपेरसम्मतः तपसे कृतसङ्कल्पो वारिदः पदि राजभिः वाक्यैः पवित्रात् पदेर्नयनैः प्राकृतिर्वै स्वकर्मबन्धप्राप्तायम यदुभिस्ते पराभवः यदेषु सर्वाणिकेषु ध्रुवो बाष्करतस्तदा अवेक्षितो भगवता महदानुद्रुमणयोः मुकुन्दाप्यक्षत बलो निस्त्रनारी बलार्णवः यज्ञमाण सुसमे स्त्री दशैर् अनुमोदितः माधुर्य उपसङ्गम्यः विज्वरेर्मुदितात्मभिः अभगेयमाणवचयः सोदमाखतवन्तिभिः सङ्गतुन्तुपैः नेतुर्वेरिदुर्यान्यनेकशः वेनावेनं मृदङ्गानि परम प्रविशति प्रभो शक्तमार्गं हृष्टजनां पदाघापिरलङ्कृतां यरुकष्टं ब्रह्मघोषेण कौതുकापत्तधोरणां निचयमानो नारिभिर् माल्यतत्यक्षदाङ्कुरैः निरीक्ष्यमाणः सस्नेहं प्रीत्युत्कलितलोचनैः आयोधनगदम वित्तमनन्तम वीरभूषणं यदराजय तत् सर्वमाहृतं प्रादिशत् प्रभुः एवं शब्ददशकृत्वस्तावत्यक्षहिनी बलः योधमाहुदराजः यदुभिः कृष्णपालितैः अक्षिण्वंस्तत्बलं सर्वं विष्णैः कृष्णतेजसा आदेशस्वेषु अनेकेषु त्यक्तो आयात्तरिभिर्नृपः अष्टादशमासंक्रामे आगामिनी तदन्तरः नारदप्रेषितो वीरः यवनः प्रत्यदर्श्यते रुरोधः मथुरामेत्यः दशभिश्च गोडिभिः दुर्लोके च प्रतित्वन्तः विष्णुं श्रुत्वा आत्मसंविदान् तं दृष्ट्वा चिन्तयत् कृष्णः सङ्घर्षणसहायवान् अहो यतन भजनं प्राप्तं शिव यदो महत् यवन अयं निरन्ते अस्मानत्य तावन्न महाबलः माहुदो अप्यत्यपास्व वा परस्व वा आगमिष्यति इत्यदोरस्यं यत्यागन्त जरासुतः
बन्धन्वदिष्यत्यथवा नेष्यते स्वपरं बलिः तस्मादत्या विधास्यामः दुर्गं तिवद दुर्गमं तत्र न्यायेन समादह्य मनम कातयामहे इति समन्त्रे भगवान् दुर्गं द्वादशयोजनम् अन्धसमत्रितहरम कृष्णात्पदं वाचीकरते दृश्यते हि द्वाष्ट्रम यज्ञानम शिल्पनैपुणम तदा प्रत्यचत्वर वेदिविर यदा वास्तुः विनिर्मितं सुरत्रम लोतत्यान विचित्रोप वनान्वितं हेम शंके दिवसप्रक्भिः स्फाटिकाट्टाल गोपुरैः राजदारुफलैः कोष्ठैः हेम कुम्भैः अलङ्कृतैः रत्नगोढैः गहैर्हेमैः महामरकतस्थलैः वास्तुष्पदीनां च गृहैर्फलभिश्च निर्मितं चादुर्वर्ण्य जनाकीर्णं यद्देव गृहोल्लसत् सुधर्मं पारिजातं च महेन्द्र प्राहिणोद्धरेः यत्र चावस्थितः मर्त्यः मर्त्यधर्मेण युज्यते श्यामिककर्णान् वर्णो हयान् शुक्लान् मनोजवान् अष्टो निधिपतिः कोशान् लोकपालो निजोदयान् यद्भवदः दत्तमाधिपत्यं ससिद्धैः सर्वं प्रत्यार्पयामासुर्हरो भूमिगदेर्नभः तत्त्वयोः प्रभावेन यत्वा सर्वजनम हरिः प्रजापालेन रामेण कृष्णः समणमन्त्रितः यज्जहाम परत्वारात् पद्ममाली निरायुधः श्री हरि नमः शर्म शरणं गोपिका जीवनस्मरण गोविंद गोविंद। श्रीमद्भागवते महापुराणे परमहंस संहितायां दशमस्कन्धे उत्तरार्धे दुर्गनिवेशनं नाम पञ्चसप्तमोऽध्यायः। श्री हरि नमः शर्म शरणं गोपिका जीवनस्मरण गोविंद गोविंद। द्वारका निर्माणम् अदि एक पञ्चसप्तमोऽध्यायः। श्रीशुकोवाच ताम्रलक्ष्य विनिष्क्रान्तम् उज्जिहानं विवोढुपं दर्शनीय तमं श्यामं पीतकौशेयवाससं श्रीवत्सवक्षसं प्राजकौस्तुभा मुक्तगन्धरं पृथुतीर्थचतुर्बाहुं नवकञ्चारुणे क्षणं नित्यप्रमुदितं श्रीमत् सुखबोलं सुजस्मितं सुमुखारविन्दं बिभ्रप्राणं स्मरन्मकरकुण्डलं वासुदेव ह्यायमिति पुमान् श्रीवत्सलकाञ्चनः चतुर्भुज अरविन्दाक्षो वनमाल्य अतिसुन्दरः लक्षणैर् नारदप्रोक्तैर्नान्यो पविदमर्हति निरायुतश्चलन् भक्त्यं वत्से अनेन निरायुतः इति निश्चित्य यवनः प्रात्रवन्तं परामुखम् अन्वदावत् जकुक्षुस्तं दुरापमपि योगिनां हस्तप्राप्तं विवात् प्राणं हरणात् स पदे पदे नीतः दर्शयता दूरम यवनेषु अत्रिगन्धरं पलायनं यदुकुलहे जातस्य तपगुदोषितम् इति क्षिपन् अनुगतो नैनं प्रावाहदाशुभः एवं क्षिप्ताभिः भगवान् प्राविशत् गिरिगन्तरम् स्वभिः प्रविष्टस्तत्रान्यं शयानं तत्र श्रीनरं नन्दसो दूरमाणिह शेते मामिह साधुपत् इति मत्पाच्युतमोडस्तं पदा समताडयत् स उत्थाय चलं सप्तः सनिर्मिल्य दुलोचने दिशः विलोकयन् पार्श्वे तमत्राक्षित् अवस्थितं सदापत्तस्य दृष्टस्य दृष्टिपातेन भारतः देहजेनाग्निना तक्तो भस्मसात् क्षणात् राजवाच को नाम स पुमाणं ब्रह्मण कस्य किं वेद्येव च अस्मद्गुहं गदा शिष्ये किं तेजो यमनर्तनः। शिशुवाच स इक्ष्वाकुकुले जातो मान्दात्रधनयो महान् वचुगन्धेदिख्यातः ब्रह्मण्य सत्यसङ्करः स याचितः सुरगणैर् आत्मरक्षणे असुरेभ्य परित्रस्तैस्तत्र क्षमं स्व अहरुचिरं तत्त्वहं ते स्वपालम् मुजुगुन्दमताब्रुवन् राजन् विरमतां पश्चात् भवन्नः परिपालनात् नरलोके परित्यज्य राजं निहतकण्टकम् अस्मन् पालयतः वीरः कस्मास्ते कामस्ते सर्वोच्चिताः सदा महेश्य भवतः ज्ञातिः अमात्यमन्त्रिणः तजाश्च तुल्यकालीयः नादनः सन्ति कालिदाः कालः बलीयान् बलिनां भगवान् ईश्वराव्ययः प्रजा कालयते क्रीडन पशुबाल यदा पशुन वरं ऋणेष्ववर्तन्ते हृदेः कैवल्यमत्यनः यग एवेश्वरस्तस्य भगवान् विष्णुरव्ययः एवमुक्तसवैः देवान् अभिवन्त्य महर्षः अशेष्ट गुहाविष्टो यत्र देवतत्तया स्वापं यादम यस्तु मध्ये बोधयत्वम् अचेतनः सत्त्वया दष्टमात्रस्तः भस्मे भवतु तत्क्षणात् यवनः भस्मसान्निधे भगवान् सात्मदर्शवः आत्मानं दर्शयामास मुचुकुन्दाय धीमते तमालोक्य गणश्यामं पेदकौशेयवाससं श्रीवत्सवक्षसं राजतकौस्तुभेन मणविराजितं चतुर्भुजं रोचमाणो वैजयन्त्यच्चमालयः चारु प्रसन्नवदनं स्मरन् मकरकुण्डलं प्रेक्षणीयं त्रिलोकस्य सानुरागस्मिदेक्षणम् अविच्य वयसमं मत्तं मृहेन्द्रोदारविक्रमं पर्यपृच्छन् महाबुद्धिस्तेजसा
तस्य दशतः संकितः शनकैः हे राजा दुर्दर्शमिव तेजसा अचुन्दवाच क्व भवानिह सम्प्राप्तो विपिने करिकक्वरे भक्तं पद्मफलाशाप्यं विचरस्युर्कण्टके किंचित् तेजस्विनां तेजः भगवान् वा विभावसः सौजसोमो मह्यंसवः लोकपाल अबरो अभिवह वन्द्यत्वं देवदेवानः प्रयाणं पुरुषशवं यद्वादसे गुहात्वान्तं प्रदीपः प्रभया यतः सुश्रसदाम् अब्जलीकम् अस्माकम् नरभङ्गव स्वजन्म कर्म गोत्रभः कथ्यतां यदि रोचते वयं तु पुरुषव्याघ्रैक्ष्वाकः शत्रुबन्धवः मोचकुन्द इति प्रोक्तो यवनास्मात्मज प्रभो चिरप्रजाकर शान्तो नित्रयो हतेन्द्रियः सयास्मिन् वचने काममख्यानाप्युत्थापितो अधुना स्वाभिः भस्मीकृतो नूनम् आत्मीयेनैव पप्पण अनन्तरं भवान् श्रीमान् लक्षित अमित्रसाधनः यदसादे अभिषक्ष्येन भूरितष्टुं न शक्नुमः अधोजसौ महाभागः माननीयसि देहि नाम एवं संभाषितो राक्षः भगवान् बोधपावनः प्रत्याह प्रकसन्मान्या मेघनाथकवीरया श्रीभुवनोवाच जन्मकर्माभिधानैः सन्धिमे अङ्गसहस्रशः न शक्यन्ते अनुसङ्ख्यातुम् अनन्तत्वान् मयाभिः क्वचित् रजंसि हे पार्थिवान् गुरुजन्मभिः गुणकर्माभिधानैः न मे जन्मानि कर्हिचित्ते कालत्रयोपपन्नानि जन्मकर्माणि मे अनुक्रमन्तो नैवान्तं गच्छन्ति परमश्रेयः तदाप्यत्यधनान्यङ्ग सुनिष्वः कथितो मम विख्यापितः विरिञ्चेन पुराहं धर्मगुप्तये भूमिर्भारायमाणानाम् असुराणां क्षयाय च अवतीर्ण यदुकुले गृहे आणगदन्तभिः वदन्ति वासुदेवेदिः वसुदेवसुतं हि माम् आलनेमिर्हदकंसः प्रलम्बात्याश्च सत्वशः अयं च यवनो तप्तः राजंस्ते दिक्पचक्षुषा स्वाहं दवाणुग्रहात्तम मुखाम्येताम् उवागतः प्रार्थितः प्रचलं पूर्वं त्वयाहं भक्तवत्सलः परान्वनिश्चराजस्य सर्वान् कामान् ददामिदे मां प्रपन्न जनः कश्चिन्न भूयो अर्हति शोचितुं श्रीशुकोवाच इत्युक्तस्तं प्रणम्याहं मुचकुन्दमुदान्वितः ज्ञात्वा नारायणं देवं गर्गवाक्यमनुस्मरन् मुचकुन्दुवाच विमोहितायं जनयीशमायः तदीयया त्वां न भजत्यनर्थतृक् सुखाय दुःख प्रभवेश सञ्चदे बृहर्षियोषित पुरुषश्च वञ्चितः लब्ध्वा जनदुर्लभमात्र मानुषं कथञ्चित् अव्यङ्गम् अयत्नतो अनग पादारविन्दं न भवत्यसन्मदिर् उत्थान्तो कोपे पतितो यथा पशुः ममेश कालो अजितः निष्फलः गतः राजश्रियोन्नतमदस्य उपपदेः मत्यात्मबुद्धेः सुदुदारघोषभूषु आसज्यमानस्य दुरन्तचिन्तया कलेवरस्मिन् गडकृत्यसन्निभे निरूढमाणो नरदेवकित्यहं मृतः हृदे बाष्पबधात्यनीकवैर्गां पर्यटंस्त्वागणयन् सुधर्मदः प्रमत्तमुच्चैर्यधिकृत्य चिन्तयः प्रवृत्तलोपं ऋषिकेशलालसं प्रमत्तमुच्चैर्यधिकृत्य चिन्तयः प्रवृत्तलोपं ऋषिकेशलालसं त्वमप्रमत्तः सहसा विपत्यसे शुल्यलिहाणो अहिरिवाघुमन्तकः पुररतिर्हेम परिष्कृतैश्चरन् पदङ्गजैर्वा हरदेव संस्थितः स एव कालेन दुरात्ययेन ते कले बलविष्कृमि भस्मसंस्थितः विरज्यत्य दिक्चक्रम् अबूद विग्रहो परासनस्तः समराजवन्तितः गृहेषु मैदुन्यं सुखेषु जोषितं क्रीडामृतपूरुष ईशनीयते करोति कर्माणि तपस्सुनिष्ठितो निवृत्तभोगस्तदवेक्षया ततत् पुनश्च भूयेयमहं स्वराडिति प्रवृत्तदर्शोन्न सुखाय कल्पते भवाभवर्गो भ्रमदो यदा भवेत् जनस्य तस्कच्युत सत्समागमः तत्संगमो यस्कि तदैव सद्गतौ परावरेशे तये जायते मदि मन्ये ममानुग्रह ईशते कृतः राज्यानुबन्ता अवगमो यदृच्छया य प्राप्यते साधुभिर्यकचर्यः वनं विभिक्षद्भिरखण्डभूभिः न कामये अन्यं दवपादसेवनात् अकिञ्चन प्रात्यतमात् परं विभः आरत्यगस्त्वं शववर्गदं हरे गृणीत हाजः परमात्मकन्तनं तस्मभिषुच्याशिषयीश सद्वतः रजस्तम सत्त्वगुणानुपन्तलः निरञ्जनं निर्गुणमत्वयं परं त्वां न्यप्तिमात्रं पुरुषं रजाम्यहं चिरमिह विजनात्तस्तप्यमानो अणुदावैर्
अविश अवितृष षडमित्रो अड़त्त शांति कथंचित शरणद समवेद तत्पदाब्जम परात्मने आपि अमृतम अशोकम पाहिमा आवन्नमीश। श्री भगवाच सार्वभौम महाराज मदिस्ते विमलोज्जिता हरिः प्रणोभितस्यापि न कामिर्विहदा यदः प्रणोभित वरैर्यत्वम् अप्रमादाय इति तत् न निर्मय्येह भक्तानाम् आशभिर्विद्यते क्वचित् यञ्चानाम् अभक्तानाम् प्राणायामादिभिर्मणः अक्षणवासनम राजन दृश्यते पुनरुत्थितः रुतितं व्यसरस्व महिं कामं मय्या विशदमानसः अस्ते नित्यतातुप्यं भक्तिर्मय्यानपायिनी शास्त्रधर्मस्थितो जन्तुनं न्यवतिरमृहयादिभिः समाहितस्तवसा जह्यकं मदुपासितः जन्मन्यानन्तर्य राजन सर्वभूत सूरतमः भूत्वात्यजवरस्त्वं वै मां वैश्यसि केवलं श्रीहरि नमः शर्म गोपिकास्मरण गोविंद गोविंद। अदत्ते पंचाशत्तमोऽध्यायः श्रीशुवाच एतं स्व अनुगृहीत अंगम कृष्णेन इक्ष्वाकुनन्तनः। श्रीशुगोवाच एतं स्व अनुगृहीत अंग कृष्णेन इक्ष्वाकुनन्तनः तं परिक्रम्य सन्नम्द्य चक्रम गुहामुखात् स वीक्ष्य क्षुल्लकान् पशून् वीरत्व वनस्पतिन् मत्वा कलिकं प्राप्तं चकाम दिशमुत्तराम तब श्रद्धा युधो दीर्घ नित्संगुह मुक्त संशयः समाधाय मन कृष्ण प्राविशत् गन्धमातनं पदरी आश्रममासत्य नरनारायणालयं सर्वत्वन्दसः सन्तस्तपसा आराधयत् हरिम भगवान् पुनरावृत्यः परिम यवनवेष्टिताम् हत्वा म्रच्य बलम हिन्द्यः तदीयं त्वारकं दलम नियमानं दले गोभिर्द्रविश्च अच्युत चोदिः आजकाम धरा सन्दस्तयोर्विंशत्यणिकपः वैलोक्यः वैकरपसम् रिपुसैन्यस्य माधव मनुष्यचेष्टामापन्नौ राजन तुत्रवधुत्रदम विहाय चित्तं विहाय वित्तं प्रचुरम् अभीतौ वीरवेदवत् पद्भ्यं पद्मपलाशाप्यं चेतुर्बहु योजनं पलायमाणोतो दृष्टः माहद प्रवसन् बलि अन्वतावत् रथानीके येषयोर् अप्रमाणवित् प्रतत्यतोरं संसन्तव तुङ्गमारुहदं गिरिमे प्रवर्षणाख्यं भगवान् नित्यताय प्रवर्षदिः गिरहो निलिनावाज्ञाय निलीनावाज्ञाय आदिकं च पदं तपः ततः गिरिमेधोभिः समन्तात अग्निमुत्सृजन् तदवुत्पत्य तरसा दह्यमाण तडादुपौ दशैकयोजना तुङ्गान् निवेदतुर्अधो भवे अलक्ष्यमाणो रिपुणां साणिकेन यदुत्तमः स्वपुरं प्रणदायादव समुद्रपरिगां तव स्वाभिः तक्ता विधि प्रसाद वन्वानुः बलकेशवं बलमाकृष्य सुमहन् मकदान माहदो वययो अणत्ता अधिपतिः श्रीमान् रैवधुः रेवतिं सुतां ब्रह्मणा चोदितः प्रादात् बलायेति पुरोदितं भगवान् अपि कोविन्त उपयेमे कुरुतः वैदर्प्यं भीष्मकसुदां श्रियो मात्रं स्वयंवरे प्रमत्य तरसाराज्ञः साल्वादीन् चैत्यपक्षगान् पर्षदं सर्वलोहानां दाक्षपुत्रः सुदामिव राजवाच भगवान् भीष्मकसुदां रुक्मिणीं रुचिराणां राक्षसेन विदारण उपयेमे यदि श्रुतं भगवान् शोधमिच्छामि कृष्णस्यामृतदेव सह यदा बाहद साल्वादीन् चत्वा कन्याम् उवाहरत् ब्रह्म कृष्ण कदा पुण्यः मातृलोकमलापहः पूर्णतृप्येत कृष्णन्वर्णः सुदक्त्यो नित्यनूतनः। शिशुवाच राजा सत्य भीष्मको नाम पितर्पाधिपतिर्महान् तस्य पञ्चापवनपुत्रः कन्यैकच्च वरानना रुक्मी अक्रजो रुक्मरथो रुक्मबाहुर् अनन्तरः रुक्मकेशो रुक्ममाली रुक्मिण्येषां स्वसा सती सौभश्रुत्य मोहन् तस्य रोगवेद्य गुणाश्रियः वृथा गतिर्गीयमाणास्तं मेनः शतसम्पतिं तां बुद्धिलक्षण उदार्य रोगशील गुणाश्रयां कृष्णस्य सदृशं भार्यां समुत्पौढं मनोददे बन्धनामिच्छतां दातुं कृष्णाय भगिनीं तव अधो निवार्य कृष्णत्विट् चैत्यम् अमन्यत तदवेत्यासिदाभाङ्गी ऐदर्पितृमणा प्रशम यजन्त्याप्तमथिजं कश्चित् कृष्णाय प्राहिण तृदम द्वारकं स समप्येत्य प्रतिहारिः प्रवेशितः अपश्यतात्यं पुरुषमासीनं काञ्चनासने दृष्ट्वा ब्रह्मण्य देवस्य तमावरुह्य यजासनात् उपवेश्यार्हयान् चक्रे यदात्मानं दिवौकसः तं भक्तवन्तं दृष्टान्तमुपकम्य सतां गतिः पाणिना अभिमृशन्
पादौ अव्यक्रस्तम् अपृच्छत् पादौ अव्यक्रस्तम् अपृच्छत् कश्चित् वरश्रेष्ठ धर्मस्ते दत्तसम्मतः अर्थनादिकृच्छणः सन्तुष्टमनसः सदा सन्तुष्टो यः वर्तेतः ब्राह्मणो येन केनचित् अहीयमानः स्वाधर्मात् स ह्यस्य अखिल कामदुःखे स ह्यस्य अखिल कामदुःखे असन्तुष्ट असकृल्लोहान् आप्नोत्यपि सुरेश्वरः असकृतलोहान् आप्नोत्यपि सुरेश्वरः किञ्चनो अभिः सन्तुष्टः सेते सर्वाङ्गविज्वरः विप्रान् स्वलाभसन्तुष्टान् साधुबोधसुहृत्तमान् निरहङ्कारिणः सन्तान् नमस्ये सरसा असकृत् काश्चित्वः कुशलं ब्रह्मण राजदो यस्य हि प्रजः सुखं वसन्ति विषयः पाल्यमानाः सम्यक्प्रियः यतस्तमाहुतः दुर्गं निस्तेज्यः यदिच्छया सर्वं न ब्रूहि अगुह्यं सर्वं न ब्रूहि अगुह्यं चेत् किं कार्यं करवामदे एवं संस्पृष्ट सम्प्रश्नः ब्राह्मण परमेश्वरेण लीला गृहीतते ह्यनः तस्मै सर्वम् अवर्णयत् ऋक्मिण्युवाच श्रुत्वा गुणान् भवनसुन्दर शृण्वतां ते निर्विश्य कर्णविवरे हृदो अङ्कतापं रवं दृशां दृशिमताम् अखिलार्थलाभं त्वयि अच्युतापि सति चित्तमपत्रवं मे आत्मा महन्त महति कुलशील रूप विद्या वयोद्रविणतामपि आत्मतुल्यं धीरापतिं कुलपति न प्रणीत कन्यः काले नृसिंह नरलोकमनो अभिरामम् धीरापतिं कुलपति न प्रणीत कन्या काले नृसिंह नरलोकमनो अभिरामम् तन्मे भवन कलत्कृत पतिरङ्गमाजायाम् आत्मर्पितश्च भवतो अत्र पिपोपितेहि मा वीरभागमविमर्शतु चैत्य आरात् गोमा यवन् मृगपतेर् बलिमम्बुजाक्ष उत्तिष्ठ तत्र नियम व्रतते विप्र गुर्वच्छनादिभिरलं भगवान् परेशः आराधितो यदि कदा कृत एत्य पाणिं गृह्णादुमेन तमकोश सुधातयो अन्ये स्वभाविनी तम अजितोत्पहने वितर्पाणे गुप्त समेत्य प्रदनापतिभिः परितः निर्मत्य चैत्य महतेन्द्र बलम प्रसख्य महाराक्षसेन वितिनोत्पह वीर्यशुल्काम् अन्धपरान्तरचरिम् अनिहत्य बन्धुं स्वाम् उत्पहे कालमिति प्रवदां जपायम् पूर्वेत्यरस्ते महदि कुलदेवी यात्रा यस्यां बहिर्नववधुर्गिरिजां वेयात् यक्षांग यस्यांग्रि पंकजरजस्नबलं महान्तो वाञ्छन्ति उमापदिर् एव आत्मतमो अपहत्यै यर्ह्याम्बुजाक्ष न लभेय यस्यांग्रि पंकजरजस्नबलं महान्तो वाञ्छन्ति उमापदिर् एव आत्मतमो अपहत्यै यर्ह्याम्बुजाक्ष न लभेय भवत्प्रसादं जह्याम् असुन् व्रतकृशान् शतजन्मभिः स्यात् जह्याम् असुन् व्रतकृशान् शतजन्मभिः स्यात् ब्राह्मणोवाच इत्येते गुह्यसन्देशः यद्देव मया हृतः विमृश्य कर्तुं यच्छात्र क्रियतां तदनन्तरम् इति श्रीमद्भागवते महापुराणे पारमहंस्य संहितायां दशमस्कन्धे उत्तरार्थे रुक्मिणी उद्वाह प्रस्तावे ते 57 श्रीहरिः शर्मः 100 ஜென்மம் எடுத்தாவது உங்களை அடைவனே தவிர நான் உங்களை அடையாம விட மாட்டேன் அப்படின்றான். சதஜன்ம ஆனா உங்களை தவிர வேற யாரையும் நான் மணக்க மாட்டேன், அப்படி மணக்க இருந்தா நான் உயிரை விட்டுருவேன் அப்படின்றான். விரதங்கள்லாம் இருந்து என்னை உடம்ப இழைச்சி அப்படி விரத கிருஷ்ணன் சதஜன்மபிகி சியாத் அப்படி உடம்பை இழைக்க செய்து அப்படி தவம் இருந்தாவது கஷ்டமா விரதங்கள் இருந்தாவது உன்னை அடையவனே தவிர அதை நான் பின்வாங்க மாட்டேன்னு சொல்றான். இந்த உறுதியான பக்தி தான் பகவானை அடையறதுக்கு ஒரே காரணம். ருக்மிணி பகவானை கிருஷ்ணன் அடைஞ்சதுக்கு காரணம் அதான். பகவான் தேடி வரும்படி பண்ணிட்டாப்பார். அந்த மனப்பான்மை வேணும். பகவான் இல்லைன்னா நான் உயிரை விட்டுடுவேன், ஆனா உன்னை அடையாம நான் போறது மாட்டேன், உயிரை விட்டாலும் விடுவேனே தவிர ஆனா உன்னை அடையணுன்ற நோக்கத்துல தான் நான் பின்வாங்க மாட்டேன் அப்படின்ற மனப்பான்மை இருப்பாரு. அதான் மெயின்.
ருக்மணி கல்யாணம் சாதாரண சரி, இப்போ கிருஷ்ணன் வந்து ஆசைப்பட்டா காதலிச்சா கல்யாணம் பண்ணா அப்படின்றதெல்லாம் இருக்கட்டும். பக்தியை பற்றி இங்கே உயர்ந்த பக்தியை பற்றி இங்கே சொல்லப்படுகிறது. அதை நம்ம புரிஞ்சுக்கணும். சரி, ஓகே. அது ஸ்ரீ ஹரி நம சர்ம சர்ம கோபிகா ஜீவனஸ்ம கோவிந்த கோவிந்த. அது 53 श्रीशुवाच वैदर्भ्य सदुदय संदेशम निशम्येदनंतर प्रकृत्य पालना पाणि में प्रकसन्निधम अप्रवृत्ते श्री भगवानुवाच तदाहमपि तच्चित्तो नित्यं तदाहमपि तच्चित्तो नित्यं च न लभे निशि वेदहं रुक्मिणा द्वेषान् अमोत्वाहो निवारितः ताम आणयिष्ये उन्मत्य राजन्य अवसदान गृह्णते मत्परामणवत्यांगीं येदसो मत्परमणवत्यांगीं येदसो अग्निशिखामिव शिशुवाच उत्पाहर्षं च व्यक्तः रुक्मिण्यः मधुसूत्रः रथं संयुज्यतामाशु तार्गेत्याह सारथिं स चास्पहि सैप्य सुग्रीव मेघपुष्पबलाहगैः युक्तं रथमुपाणीह तस्थौ प्राञ्जलिरकृतः आरुह्य शन्दनं सौरिध्वजमारोप्य दुर्नगैः आनत्तादेहरात्रेण विदर्प अगमथैः राजस्वकुण्डिनपतिः पुत्रस्नेह वसंगतः शिशुबालाय स्वां कन्यां दास्यन् कर्मण्यहारयत्ते परं संभ्रष्ट संसिक्त मार्गदत्या चतुष्पदं क्षेत्रध्वजा पदाकाव्यस्तोरणैः सबलङ्कृतं सकन्दमाल्याभरणैर्विरजो अम्बरभूषितः जुष्टं श्रीपुरुषः श्रीमद्गृहे अगुरुदूपितैः पितॄन् देवान् समर्प्यच्च विप्रं च विधिवन् नृपः भोजयित्वा यदा न्यायं वाचिकामास मङ्गलं सस्नादं सदिं कन्यां कृतकौतुकमङ्गलम् अगदां सुखयुक्मेन विभूषितभूषणोत्तमः चक्रुसामरुक्य यजुर्मन्त्रवत्वः लक्ष्मणध्वजोत्तमः पुरोहित अदुर्वित्त वैजुहावः गृहसन्तये हिरण्यरूप्याभासंसे तलं च गुडमिश्रितां प्रातःदेनश्च राजा विधिविताम्बरः एवं चेदिपदी राजा तमको सुदाय वैः कारयामास मन्त्रक्षैः सर्वमप्युतयोचितं मदच्युद्भिर् गजानीकैः स्यन्दनैर्हेममालिभिः तस्यस्पसङ्कुलैः सैन्यैः परितः कुण्डिनं ययौ तं वै विदर्पाधिपतिः समप्येत्य अभिपूज्य च निवेशयामास मुदः कल्पितान्यनिवेशने तत्र सर्वो जरासन्धो तद्भक्तः विदुरतः आजग्मुश्चैत्यभक्षीयः पौण्ड्रकात्यः सहर्षसः कृष्णरामत्पिशो यत्तः कन्यामचैत्याय साधिमुदं यत्यागत्य हरेत्कृष्णः रामच्चेत् यदिविर्वृतः योत्स्यामः सफलास्तेन यदि निश्चित मानसाः आजग्मुर्बोभुजः सर्वे समग्रबलवाहनाः श्रुत्वैदत्त भगवान् रामः विवक्षीयन् प्रबोद्यमं कृष्णं चैकं गदं हर्तुं कन्यां कलहसङ्कितः फलेनमहदासात्तं प्रातुस्नेह परिप्लुतः त्वरितः कुण्डिनं प्रागात् अजास्परदपट्टिभिः भीष्मकन्या वरारोह काङ्क्षन्त्यागमनं हरेः प्रजापत्तिम् अपश्यन्ति तुजस्याचिन्तयत्तदा अहो त्रियां आंदरित वत्पाहो मे अल्परथसः न गच्छति अरविन्दाक्षो नाहं यज्ञत्र कारणं स्वाभिना वर्तते अत्याभिः मत्सन्देशहरो द्विजः अविमयि अणवत्यात्मः दुष्टः किञ्चित् जुगुप्सितं मत्पाणिग्रहणे नूनम नायादिः कृतकृत्रिमः दुर्भगाय न मे दादः नानुकूलो महेश्वरः देवीवः विमुखा गौरी रुद्राणि गिरिजा सति एवं चिन्तयते बालगोविन्द हृदमानसः न्यमीडयत कालज्ञः नेत्रे चासु कलाकुले एवं वत्वः प्रतीक्षन्त्या गोविन्दागमनं तपः वामभूरुर्भुजो नेत्रमस्फुरन् प्रियभाषिणः आदकृष्णविनिर्दिष्टः स एव त्वजसत्तमः अन्धपरचरिं देवी राजपुत्रीं तदर्शः सदं प्रहृष्टवदनम् अव्याक्रात्मगतिं सति आलक्ष्य लक्षणाभिज्ञा समपृच्छ शुचिस्मिता तस्य आवेद यत् प्राप्तं सशंस यदनन्तरम् उक्तं च सत्यवचनम् आत्मोपनयनं स्प्रति तमा कथं समाज्ञाय वैदर्भ्य हृष्टमानसः न पश्यन्ति ब्राह्मणाय प्रियमन्यन्ननाम स प्राप्त सत्त्वा दुहितुर् उत्वाह प्राप्त सत्त्वा दुहितुर् उत्वाह प्रेक्षणोत्सुकौ अव्ययात् दूर्यघोषिणः रामकृष्ण समर्पणैः मधुवर्कमुपाणीयः वासांसि व्रजांसि सह
उपायनानि अभिष्टानि विधिवत् समभोजयत् तयोर्निवेशनम श्रीमत्ोपकल्प्य महामतिः ससैन्ययोः सानुकयो आदित्यमपि ददे यतः एवं रक्तं समेतानं यदा भीतिं यदा वयः यदा बलं यदा वित्तं सर्वैः कामैः समर्हयत् कृष्णमाहलमागद्यः वितर्पपुरवासिनः आगत्य नेत्राञ्जलिभिः पवस्तन्मुखभङ्गचम अस्यैव बाध्या भवितम् रुक्मिण्यर्हति नापरा असौ अप्याणपत्यात्मा वैक्ष्म्या समुचितपदिः किञ्चित् सुचरितं यन्नस्तेन दुष्टस्त्रीलोककृत् अणुकृष्णादकृष्णादः वैदर्भ्य पाणिमच्युतः एवं प्रेम कलापत्ता वदन्ति स्म पुरोगसः कन्यः चान्दपुरात् प्रागात् बडर्गुप्ता अम्बिकालयं बडिर्गुप्ता अम्बिकालयं पद्यमृणयोः द्रष्टुं भवान्या पादपल्लवम् स चाणत्यायति सम्यङ् मुहन्त चरणाम्बुजम् स चाणत्यायति सम्यङ् मुहन्त चरणाम्बुजम् यदमं मातृभिः सात्वं सखिभिः परिवारिदा भक्तराजबढैः सुरैः सन्नत्तैरुद्युक्तदायुधैः मृदङ्गसङ्गपणवस्तूर्यवैर्यश्च जग्निर्हे दानोपहार बलिभिर्वारमुख्यसहसः सगन्धवस्त्रापरणे ध्वजपत्न्यः स्वलङ्कृताः कायन्तश्च स्तुवन्तश्च कायकः वाद्यवादकः परिवार्ये वधुं जग्मः सोदमा कथवन्तिनः सत्य देवि सदनं तौदपादकराम्बुजा उपस्पश्य सन्तः प्रवेश अम्बिकान्तिकं तां वै प्रवेशो बालं विदिग्धः विप्रयोषितः भवानीं भवन्तयान् चक्रुर् बहु पत्नीं भवान् पिताम नामस्य त्वाम्बिके अभीक्ष्णं स्वसन्तानयुतां शिवां मोयात्पतिर्मे भगवान् कृष्णस्तदनुमोदतां अद्भुतगन्धाक्षरैर्दुर्भिर्वासशृङ्ग माल्यभूषणैः आणुबहार बलिभिः प्रतिभा बलिभिः पृथक् विप्रस्तैः पदिमध्यस्थतः तैः समभोजयत् लवणभूपताम्बुलः कण्ठसूत्र बलिक्षुभिः तस्य स्त्रयस्ता तद्दुः शेषं ययुजुर् आशिषः ताप्यदेभिः तमश्चक्रे शेषं च चक्रुहे वधुः मणिप्रथमतः त्यक्त्वा निश्चक्राम अम्बिकागृहात् प्रहृत्यवर्णः प्रत्यां रत्नमुत्रोपशोभिना तां देवमायामिव वीरमोहिनीं सुमत्यमं कुण्डलमण्डितारणमस्यामं निदम्बार्पित रत्नमेखलां व्यञ्जस्तनिं कुन्दलसङ्गीतेक्षणां सुजस्मितां बिम्बफलादरत्युति सोनायमानत्यजं कुन्दकुट्मलां पदा चलन्ति कलहंसगामिनीं सिञ्जत् कला नूबरधामशोभिना विलोक्य विरह मुमुः समाकतः यशस्विनः तत्कृतः हृच्छयार्तिताः यामिक्षतेन्द्रपतयस्तत् उदारहास देवीरावलोकहृतचेतस उज्जितास्त्रः वेदक्षुदौ कजलदास्पगता विमूढा यात्राचलेन हरये अर्पयदीं स्वशोभां शैवं शनैश्चलयति चलपद्मकोश प्राप्तिं तदा भगवतः प्रसमीक्षमाणः उत्सार्य वामखरजैरलघान् अभाङ्गैः प्राप्तं हर्यैक्षत नृपान् तदृशे अच्युतं स ताम्राजकन्यं अदमारुरुक्षतिं दहारकृष्णत्वशतं समीक्षतं तदं समारोप्य सुवर्णरक्षणं राजन्यचक्रं परिभूय बाधवः तदो ययो राम पुरोगमैः शनैः सुगालमत्यादिव भागहृद्हरिः तं मानः स्वाभिभवं यशक्षयं हरे झरासन्दवशान्नसेहिरे अहोदिकस्मान् यश आत्ततन्वनाम गोवैर्हृदमकेसरीणां मृगैरिव श्री हरिनव शर्म शर्म गोविगाजोणस्मरण गोविंद गोविंद अद चतुष्पञ्चाशत्तमोऽध्यायः शेषुकोवाच यदि सर्वेषु संवृत्तः वाहनारुह्य विदंशिताः स्वैश्वर्यबलैः परिक्रन्तः अन्वियुर्धृतकार्मुकः तानापदत आरुह्यः यादवानीकयोधपाः तस्तुस्तत्सम्मुखा राजन् विस्फुज्य स्वधनुंशिते अश्वपृष्ठे गजस्कन्धे अधोपस्थे च कौविदः मोच सर्वशरणिमेघ अत्रिष्वभो यदा पत्युर्बलं सलासारश्चन्नम भिक्ष्य सुमत्यमा सवर्णमक्ष तत्वक्रम
वैविक्फललोचनः तस्य भगवान् अस्मः वै वामलोचने विदंशत्य अधुनैव एतत् दावके सत्रवं बलम तेषां तत्विक्रमं विरह मदं कदसङ्घर्षणादयः अमृष्यमाण नाराचिर चक्षुर्हयकचान् बलदाने फेदशरं चिरदिनाम् अस्मिनां वजनं भुविः सकुण्डलगिरीटाणिः स्वश्लीशानि च कोडिशः हस्त सासि अदेश्वासः करवः गुरवो अङ्ग्रियः आस्वास्पदरनागोष्ट्र करमत्य शिरंसिज अन्यमाण फलानिका वृष्टिभिर्जयकाङ्क्षिभिः राजन विमुखः चक्र जरासन्धफलत्सरः शिशुपालं समप्येत्य ततदारं विवादुरं नष्टत्वशं गदोत्साहं सुष्यत् बदनम् अब्रुवन् बहु पुरुषसाधुल दौर्मणस्यमिदं त्यज न प्रियो राजनिष्ठो इष्टः देहेषु दृश्यते यदा तारमये योषं तृत्यते कुहगेच्छया एवं ईश्वरतन्त्रो अयमेघते सुखतुक्पयोः सौरः शब्ददशाहं पहिः संयुगानि पराजितः त्रयोविंशतिभिः सैन्यर्जिक्य एकमहं परम तथाप्यहं न शोचामि न प्रहृष्यामि तर्हि कालेन दैवयुक्तेन राजन्वित्राविदं जगत् अधुनापि वयं सर्वे वीरयूथवाः पराजितः पल्कुतन्त्रयुधिभिः कृष्णपालितः रिभवः जयजिक्यर् अधुना काल आत्मानुसारिणी तदा वयं विचर्ष्यामः यदा काल प्रदक्षिणः एवं प्रबोधितः मित्र चैत्यो आघात् साणकपुरम् अतशेष पुनस्ताभिः युः स्वं स्वं पुरं कृपा ऋग्वेद राक्षसोत्पाहं कृष्णत्वित् असगन् स्वसुः पृष्ठद अन्धकमत् कृष्णमक्षहिन्या मृतोबलिः ऋक्म्यवर्षे स्वसंवृत्तः शन्पदं सर्पपूपुचां प्रतिचक्तिः महाबाहुर्दंशितः स शरासनः आहत्य समरे कृष्णम् अप्रत्यूह्य च रुक्मिणीं कुण्डिनं न प्रवेक्ष्यामि आहत्य समरे कृष्णम् अप्रत्यूह्य च रुक्मिणीं कुण्डिनं न प्रवेक्ष्यामि सत्यमेतद् ब्रवीमि वः यत्तरतमारुह्य सारथिं प्राहुः सत्वरः चोदयास्मान् यदा कृष्णस्तस्यद्मे संयुगं भवेत् अत्यहं निषिद्धे बाणिर्बालस्य सुधर्मदेः निश्चयविद्यमदं जेन स्वसां मे प्रसवं हृदा विगतमान कुमुदिन् ईश्वरस्य अप्रमाणवित् तदेनैकेन कोविन्तं दृष्टेत्य यदा क्वयत् धनुर्विकृष्य सुदृढं जग्ने कृष्णं त्रिवीक्षरैः आहचात्रखडं दृष्ट यदुनमकुलपांसन तत्र यास्य स्वसारम्यः मुषित्वा त्वांशवत्थभिः हरिष्यत्यमदं मन्त मायेन कूडयोजनः यावन्नमे हतो बाणः शयीदा मञ्चदारिकां स्मयन् कृष्णो धनुश्चित्वा शर्भिर्विव्याद रुक्मिणम् अष्टविश्चद्रुह वाहन ताप्यं सोदं त्वचं त्रिभिः स चान्यत् धनुरादाय कृष्णं विव्याद पञ्चभिः तैस्तार्धः स्वरूकैस्तु चेच्छेदः धनुरच्युतः प्रणरञ्जत्वोपादत्त तदप्यच्चनत्तव्ययः परिगं प्रत्यक्षं सोलं चर्मासिः शक्तितोमरौ यच्छतायुधम् आदत्त तत्सर्वं स्व अचिनत्हरिः तदोः रथात् अपप्रत्य कर्कपाणिर्जिगांसया कृष्णमप्यत्रवत् कृतः पतङ्ग इव पावकं तस्य चापदतः कर्कं तलसश्चर्म अच्छेषुभिः चित्वासिमाददे तिक्मं रुक्मिणं हन्तमुद्यतः दृष्ट्वा प्रात्रपदोत्योगं रुक्मिणिः भयविक्वला पदित्वः पादयोर्बत्तुर्वाच कर्णं सदि योगेश्वर अप्रमेयात्मने देवदेव जगत्पदे योगेश्वर अप्रमेयात्मने देवदेव जगत्पदे हन्तुं नर्हसि कल्याण ब्रादरं मे महाभुज शिशुवाच दया परित्रास विकम्पिताङ्कया त्वचा वसुष्यन् मुहुरुक्तकण्ठया कादर्य संसिद हेममार्यः गृहीतपादकर्णो न्यवर्तद शैलेन बत्वा तमसाधुकारिणं स स्मश्रुकेशं प्रवपन् व्यरूपयत् तावन्ममर्तः परसैन्यमद्भुतं यदुप्रविर नलिनीं यदा गजाः कृष्णान्तिकमभवप्रत्यः तत्र रुक्मिणं तदा बोधं हदप्रायं दृष्ट्वा संघर्षणो विभो विमुच्य त्वं कर्णः भगवान् कृष्णमब्रवीत् असात्विदं तया कृष्ण कथमस्मत् जुगुप्सितं रावणं स्मश्रुकेशानां वैरूप्यं सहोदवतः मयिवास्मान् सात्यसूयेद भ्रातृवैरूप्य चिन्तया सुखदुःखदोः न चान्विहास्ति यतः स्वकृतबुक् उपमान् बन्धुर्वदार्थ दोषो अभि
न बन्धुर्वदमर्हति त्याजस्मिन्नेव दोषेण हतकिं हन्यते पुनः क्षत्रियाणामयं धर्म प्रजापतिर्विनिर्मितः प्राताभिः प्रातरं हन्यते येन घोरतरस्ततः राजस्य भूमिवृत्तस्य स्त्रियो बाणस्य तेजसः मानिनो अन्यस्य बाह्येदः श्रीमदान्तः क्षिपन्ति तवेयं वशमापुत्तिः सर्वभूतेषु दुष्कृतं यन्मन्यस्य तथा पत्रं सुहृदं पत्रमज्ञवत् आत्ममोहो प्रणाम्येष कल्प्यते देवमायः सुहृत् दुष्कृत उदासीन इति देहात्ममानिनाम एक एव परोक्षात्मा सर्वेषामभिदेहिनां नानेव गृह्यते मूढैर्यदा ज्योतिर्यदा नभः देह अत्यन्तवान् येष द्रव्य प्राणगुणात्मकः आत्मन्यविद्यया क्लुप्तः संसार यदि देहिनम् आत्मनो अन्येन संयोगो वियोगः चासदस्सति तच्छेदत्वात् तत्प्रसिद्धिर्दृक् रूपाप्यां यदा रवेः जन्मादयस्तु देहस्य तच्छेदत्वात् तत् प्रसिद्धिर्दृक् रूपाप्यां यदा रवेः जन्मादयस्तु देहस्य विक्रियः तान्पण क्वचित् कलानामिव नैवेन्दुर्मृदिष्यस्य गुहुरिव यदा शयन आत्मान विषयान फलमेव च अनुभुङ्क्तः अप्यसत्यत्ते तदा आप्नोत्यबुधो भवम् अनुभुङ्क्ते अप्यबल असत्यत्ते तदा आप्नोत्यबुधो भवम् तस्मात् अज्ञानजम सोहम् आत्मशोष विमोहनम् तत्त्वज्ञानेन सत्यः स्वस्थः भव शुचिस्मिते शिशुगोज एवं भगवता तद्भिः रामेण प्रतिबोधिता अयमनस्य फलित्यच्च मनोबुद्ध्या समादते प्राणावशेष वसुष्ट तिड्भिर्हदबलप्रभः स्मरण विरूपकरणम् वदतात्ममनोरथः चक्रभोजकरं नाम निवासाय महत्परम महत्पातुर्मध्यम कृष्णम् अप्रत्युह्य यवीयसीं कुण्डिनं न प्रवेक्ष्यामि इत्युक्त्वा तत्रावसत्रुषा भगवान् भीष्मकसदां एवं निर्जित्य भूमिपान् परमाणीय विधिवत् उभयेम गुरुत्वः तथा महोत्सवो नृणम यदुपद्यं गृहे गृहे अभूत् अनन्यभावनं कृष्ण यदुपदौ नृप नरानार्यस्य मुदः प्रमष्टमणिकुण्डलः पारिबर्हम् उवाचक्रुर्वरयोश्चित्रवाससोः सा वृष्णिर्युत्तविदेन्द्र केतुभिः विचित्रमाल्य अंबर रत्नतोरणिः बभौ प्रदित्वार्युवक्लुप्त मंगले आपूर्णकुंभ अगुरु धूपदीपकैः शक्तमार्गा मदचिद्भिर् आहूत प्रेष्ठभूभुजां गजत्वात्सु परामृष्टरम्बाभूगोपशोभिता पुरसञ्जय कैकेय विदर्प यदुकुन्तयः यदो मुमुतिर्हे तस्मिन् सम्प्रमात् परिदावदां रुक्मिण्यहरणं सत्त्वा गेयमाणं ततस्ततः राजन राजकन्याश्च बभूवुर्वृषविस्मिताः द्वारकायाम् अभूत् राजन महामोद परोगसम रुक्मिण्या रमयोपेदं दृष्ट्वा कृष्णं श्रियपदिं द्वारकायाम् अभूत् राजन महामोदः परोगसम रुक्मिण्या रमयोपेदं दृष्ट्वा कृष्णं श्रियपदिं श्रीमद्भागवते महापुराणे पारमहंस्य संहितायां दशमस्कन्धे उत्तरार्धे रुक्मिण्युत्वाहे सप्तमोऽध्यायः श्रीहरिवर्षः अध पंचपञ्चाशत्तमोऽध्यायः श्रीशुकोवाच कामस्तु वासुदेवं स तक्तप्राक्कृतमन्यना देहोपपत्तये भूयस्तमेव प्रत्यपत्यते श्रीहरिवर्षः गोपिका जीवनस्मरण गोविंद गोविंद रुक्मिणी कल्याणं वैभोगमे सीता कल्याण वैभोगमे रुक्मिणी कल्याण वैभोगमे राधा कल्याण वैभोगमे रुक्मिणी कल्याणம் ஸ்ரீயப்பதியா பகவான் பிரகாசிக்கிறான் தொடப்பத்தி கிடைக்கும். அதாவது அவங்க வீட்டில் வந்து சம்மதிப்பாங்களாம். வசுதேவர் இடத்துல போய் வசுதேவர்னு நீ போய் பரவாயில்லப்பா ஊரா மட்டும் பொண்ணுலாம் இட்டுனாப்பா நான் கல்யாணம் பண்ணி வைக்கிறேன் அப்படின்னு சொல்லுவாங்களாம் அந்த அப்பா அம்மா. தேவி வசுதேவர் அப்படியேப்பட்ட அப்பா அம்மா பரவாயில்லப்பா போய் கத்திடுவா பொண்ணு இட்டுனா நம்ம கல்யாணம் பண்ணிக்கிறோம்ப்பா நாங்கள் அப்படின்னு அப்படியேப்பட்ட அப்பா அம்மா. நல்ல அப்பா அம்மா. கிருஷ்ணனுக்கு ஏற்ற அப்பா அம்மா வசுதேவர் தேவகி. பொண்ணு தூக்கின்னு வந்துட்டியாப்பா சரி கல்யாணம் நான் தான் ரெடியாக இருக்கிறேன் எல்லாம் மேலே தலை வாத்தியங்களோட கல்யாணம் பண்ணிக்கலான்ட்டு சீக்கிரம் தூக்கின்னு வரும்னு பார்த்தேன். ஓகே பொண்ணு தூக்கின்னு வந்துட்டியா இந்த பொண்ணு தானா
ருக்மிணி அம்மா நீ தானம்மா, உனக்கு சம்மந்தம் தானம்மா? ரொம்ப சம்மதம். ஓகே ஓகே ஓகே. அப்புறம் 2 பேரும் கல்யாணம் பண்ணிக்கலாம்னு சொல்லிட்டு கற்கரை புரோகிதரை வச்சு அழகா கல்யாணம் பண்ணிப்பாங்க. லக்ஷ்மி கல்யாணமே வைபோகமே, சீதா கல்யாண வைபோகமே. அருமையான ஊஞ்சல் ஆட்டி அவளுக்கு திருமாங்கல்யம் சுட்டி கற்கரை புரோகிதராக இருந்து அவங்களுக்கு சுட்டி அவங்களுக்கு அருமையான அக்னியை வளம் வந்து அவருக்கு பாலும் பழமும் கொடுத்து சந்தோஷப்பட்டு இப்போ ஸ்ரீயப்பதி ரொம்ப சந்தோஷமா இருக்கிறான். எல்லாருக்கும் கேட்குற வரங்கள்லாம் கொடுப்பான். அப்படியேப்பட்ட ஸ்ரீயப்பதியான ருக்மிணி கிருஷ்ணனா பிரகாசிக்கிறான் பகவான். நல்ல குடும்பம், கிருஷ்ண குடும்பம். ஹரே கிருஷ்ணா கிருஷ்ண கிருஷ்ண ஹரே ஹரே, ஹரே ராம் ராம ராம ஹரே ஹரே. இனிமேல் பொண்ணுங்களை நிறைய தீவிர போறான் பார். அஷ்டமகிஷி கல்யாணம்னா அப்படிதான். சில பேர் பயந்து மரியாதையா கொண்டு வந்து பொண்ணு ஊத்துருவாங்க. அவந்தி தேசபுர வாசிகள் விந்தாணு விந்தர்கள் சகோதரர்கள் பொண்ணு எதுவும் குத்துருவாங்க. கல்யாணம் பண்ணி போப்பா, நீ எதுக்கு சண்டை கடலாம் போட்டுன்னு வேணாம்ப்பா, நீ பொண்ணு இட்டும் போ அப்படின்னு குத்து அனுப்பிச்சுடுவாங்க பொண்ணை. அது சில பேர் வீரிய சுல்கம் 7 காளைகள் அடிக்கி நக்னஜித்தனுடைய பெண் லக்ஷ்மணா கல்யாணம் பண்ணி போறாரு. இதெல்லாம் அருமையான விஷயங்கள். அஷ்டமகிஷி கல்யாணம் வித்தியாசமா இருக்கும் ஒவ்வொரு கல்யாணமும். சத்யாவை கல்யாணம் பண்ணிக்கிறது, சத்யபாமையை கல்யாணம் பண்ணிக்கிறது, ஜாம்போதி கல்யாணம் பண்ணிக்கிறது ரொம்ப விசேஷமா இருக்கும். இப்போதான் ருக்மிணி கல்யாணம் முதல்ல அக்கௌண்ட் ஓபன் பண்ணிக்கிறாரு. இனிமேல் தொடர்ந்து வரும் நிறைய பெண்கள். இந்த அஷ்டமகிஷம் மட்டும் இல்லை, இன்னும் ஆயிரக்கணக்கான பெண்கள் வர போறாங்க. நரகாசுரங்கள்லேருந்து 16,008 வாங்க தாராளமா வாங்க. நான் எத்தனை பேர் வேணா கல்யாணம் பண்ணிக்க தயாரா இருக்கிறேன். பெரிய குடும்பஸ்தன், தாராள மனம் படைத்தவன் கிருஷ்ணன். எத்தனை பெண்கள் வந்தாலும் ஏத்துப்பான். கல்யாணம்னா கல்யாண கிருஷ்ணனாவே இருக்கலாம் ஒரு பகவான். கல்யாண கிருஷ்ணனே அவனுக்கு பேர். அவனுக்கு கிருஷ்ணா இதெல்லாம் கேட்டா கல்யாணம் நடக்காதவங்கலாம் நடக்கும்னு சொல்லுவாங்க. சரியா தெரியல எனக்கு. ஏன்னா இது பௌதிக கல்யாணம் கிடையாது, இது ஆன்மீகமான கல்யாணம். ஜீவாத்மா பரமாத்மா இணையுது. அதனால இது பௌதிகமா வேணா இது கல்யாணம் கேட்டா கல்யாணம் நடக்கும் அப்படின்னு சொல்றாங்க. உண்மைதான். ஆனா இங்க பல்சுத்தி அப்படி காணும். ஆனா அப்படி மகான்கள் சொன்னாங்கன்னா அது சத்தியம்தான், அதை மறுக்க முடியாது. ஓகே. ஆனா அதுக்காக ருக்மிணி கல்யாணம் படிக்கூடாது. பகவானிடத்துல பக்தி உண்டாகணுன்றதுக்காக நம்ம படிக்கணும், இதெல்லாம் பாராயணம் பண்ணணும். சரி, ஹரே நம சர்ம. பகவத் பக்தி வந்துச்சுனாவே எல்லாமே கிடைச்சிடும். பௌதிகமான சௌக்கியங்கள்லாம் பின்னாடி பின்தொடர்ந்து வரும், அதெல்லாம் தன்னாலே கிடைக்கும். இது போதுமானது, பக்தியே போதுமானது. அந்த ருக்மிணி கிருஷ்ணன் நமக்கு எல்லாருக்கும் பரிபூர்ணமான ஆசீர்வாதங்கள் பொழியட்டும். நம்ம நியாயமான சங்கல்பங்கள்லாம் நிறைவேற்றட்டும். ஹரே கிருஷ்ணா கிருஷ்ண ஹரே ஹரே, ஹரே ராம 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 ஹரே. சீதாபதே ராம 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 ராம. சீதா கல்யாணமே ரகுபதி, சீதாராம கல்யாணம், சீதாராம கல்யாணமே வைபோகமே. ராம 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 ராம. சீதாபதே ராம ராம, என்னதான் ராமரை விட முடியாது. சீதாபதே ராம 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 ராம. கிருஷ்ணரை விட்டு விட முடியாது, 2 பேரும் ஒருத்தன் தானே. ருக்மிணி கிருஷ்ண பகவானுக்கு ஜெய். சீதாபதி ராம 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 ராம. श्री राम संगीत की जय. आंजनेय स्वामी की जय. स्वस्ति प्रजाप्य परिपालयन्तां न्यायेन मार्गेण मह्यमैषः को ब्राह्मणेभ्यः सोमस्य नित्यं लोकाः समस्ताः सुखिनो भवन्तु. कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात्. कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात्. करोमि यत् सकलं परस्मै नारायणाय इति समर्पयामि. सर्वं श्रीकृष्णार्पणमस्तु. श्री हरे नमः. शरण गोपिका अर्जुन गोविंद गोविंद. जय जानकांत स्वामी जय. जय राम राम. आंजनेय स्वामी की जय. हर राम पार्वती हर महादेव सिद्धिविनायक स्वामी की जय. आंजनेय स्वामी की जय. सकल साधु मंडली की जय. राम राम राम. ब्रह्मश्री सुंदर स्वामी की जय. श्री प्रभात की जय. सकल साधु मंडली की जय. राम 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 राम. आंजनेय स्वामी की जय. राम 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 राम. அருமையான பாகவதம். அப்பா எப்படியோ படிச்சு முடிச்சாச்சு, ரொம்ப சந்தோஷம். என்ன எவ்வளோ கஷ்டம் தெரியுமா படிக்கிறது? படிக்கிறவங்களுக்கு தான் தெரியும் அவ்வளோ கஷ்டம். ஏதோ பகவான் அணுகிறதுனால ஏதோ அப்படியே அடிச்சு தள்ளியும் போகுது. இல்லாட்டி நம்மளால முடியுமா படிக்கிறதுக்கு? எல்லாம் கிருஷ்ண அனுகிரகம், ராம அனுகிரகம், ராமகிருஷ்ணனுடைய அனுகிரகம் தான் காரணம். ராம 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 ராம. சீதாராமன் நம்மளை காப்பாற்றட்டும், ருக்மிணி கிருஷ்ணன் நம்மளை காப்பாற்றட்டும். ராம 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 ராம. आंजनेय स्वामी की जय. सर्व साधु की जय. राम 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 राम.